सः वदति यद् परामर्शस्य भवद्भिः लक्षणं ज्ञातं व्याप्ति विशिष्ट पक्षधर्मता ज्ञानं परामर्शः तत्र तत्र आकारः कः स्यात् वाणिव्याप्य धूमवान् अयं पर्वतः तत्र एतत्तु भवद्भिः सङ्घटनमेव कृतम् एकस्मिन् स्थले पर्वतो वाणिमान् धूमात् यदि सङ्घटनं न वक्तव्यं केवलं सामान्यतया तस्य आकारः वक्तव्यः चेत् कथं वक्तव्यम् साध्यव्याप्य हेतुमान् अयं पक्षः साध्यव्याप्य हेतुमान् अयं पक्षः अवगतं न तो तस्य तात्पर्यं ज्ञातं नु साध्यव्याप्य इत्युक्ते साध्यनिरूपिता व्याप्ति तद्वान् व्याप्य इत्युक्ते व्याप्तिमान् अभूत् तो साध्यस्य अन्वयः व्याप्तौ अस्ति साध्यनिरूपिता व्याप्ति पुनः व्याप्तिः धूमे अस्ति व्याप्तिमान् धूमः अस्ति न वा तो साध्य निरूपिता व्याप्तिमान् धूमः हेतु तद्वान् पक्षः इति उक्तं नु भवद्भिः इदानीं व्याप्तिः यदुच्यते भवद्भिः तत्र व्याप्ति इति नोक्त्वा व्याप्ति इति पदं नोक्त्वा तत्र साक्षात् व्याप्तेः लक्षणमेव योजयतु व्याप्तेः त्रीणि लक्षणानि सन्ति तो त्रिष्वपि स्थलेषु पृथक् पृथक् परामर्शस्य आकारः स्यात् स्यान्न वा स्यात् न वा साध्य व्याप्य हेतुमान् अयं पक्षः तत्र साध्य व्याप्य इत्युक्ते व्याप्तिमान् तो व्याप्ति इत्यस्य स्थाने तत्र साक्षात् व्याप्तेः लक्षणं स्थापनीयम् एकमेकं कृत्वा इति कृत्वा त्रयः परामर्शाः भविष्यन्ति न वा इदानीं स्थापयतु क्रमेण प्रथमं पूर्वपक्षे अन्वयेऽपि पूर्वपक्षव्याप्तिः या वर्तते तत् स्थापयित्वा लक्षणं कः वक्तुं शक्नोति वदन्तु निरूपिता तु न अस्माभिः साध्यव्याप्य हेतुमान् इति उच्यते चेत् तत्र निरूपिता अस्माभिः नास्ति किमपि कर्तव्यं भवद्भिः वैशिष्ट्यं किमपि वक्तव्यं नास्ति यद् लिखितम् अस्ति तदेव वक्तव्यं तत्र व्याप्तिः यद् अस्ति तत्र व्याप्तेः लक्षणं वक्तव्यं तावदेव निरूपित फिरूपित न कर्तव्यं भवन्तः विद्वांसः सन्ति अस्माभिः ज्ञातम् इदानीं केवलं व्याप्तेः स्थाने व्याप्तेः लक्षणं वदतु इति कृत्वा लक्षणं यदि आयाति परामर्शस्य आकारः यदि आयाति चेत् वदतु कियती बुद्धिरस्ति इति ज्ञातुम् अहम् इच्छामि चलतु वदतु एक वदतु भवान् यदि नायाति चेत् अग्रे साध्याभाववद वृत्ति साध्याभाववद वृत्तित्ववान् हेतुः वृत्तित्ववान् हेतुः अयं पक्षः साध्याभाववद वृत्तित्ववान् हेतुमान् अयं पक्षः साध्यावद वृत्तित्ववान् हेतुमान् अयं पक्षः सम्यक् अस्ति पुनः वदतु एकवारं कुत्र कुत्र अस्ति सर्वे श्रोतव्यम् अत्र सत्यमस्ति वा असत्यं तद् वक्तव्यं यदि असत्यमस्ति चेत् किं सत्यं स्यात् इत्यपि वक्तव्यम् यदि सत्यमस्ति कथं सत्यमस्ति तद् वक्तव्यं वदतु साध्याभाववद वृत्तित्ववान् हेतुमान् अयं पक्षः सम्यक् अस्ति अत्र साध्यस्य एकवारमेव उच्चारणं भवेत् तत्र साध्यनिरूपित व्याप्ति इति तात्पर्यमस्ति नु तो साध्यपदं वारद्वयं किमर्थम् उच्चारणं तत्र साध्यता तु आरम्भः भवति तदेव वदतु साक्षात् साध्याभाववद वृत्तित्ववान् अनेन तदेव आगतम् अत्र साध्यनिरूपिता व्याप्तिः अस्ति इति आगतमेव अनेन अवगतं नु पुनः वारद्वयं साध्यम् इति मास्तु नावगतम् वदतु साध्याभाववृत्तित्ववान् हेतुमान् अयं पक्षः साध्याभाववृत्तित्ववान् किं प्रतिवारं भवद्भिः अन्यम् उच्यमानमस्ति
अंडभण्डायमानं कदाचित् वद वदति कदाचित् अवद वदति किं वदन् अस्ति भवान्? साध्याभाववद वृत्तित्ववान् हेतुमान् अयं पक्षः। वदतु। साध्याभाववद वृत्तित्ववान् हेतुमान् अयं पक्षः। साध्याभाववद वृत्तित्ववान् हेतुमान् अयं पक्षः। साध्याभाववद वृत्तित्ववद् हेतुमान् अयं पक्षः। समासः कृतः। किमर्थं? कारणं तस्य साध्याभाववृत्तित्ववान् हेतुः अस्ति न, तो तस्य समासः आवश्यकः अस्ति न। समासः आवश्यकः, सम्यक् एव। कारणं हेतुमान् हेतुमान् अस्ति, अग्रे मतु प्रत्ययः अस्ति, मतु सामर्थ्यं विना नागमिष्यति। यतोहि समर्थं साकांक्षम् असमर्थं भवति। तत्र हेतुपदं यदि विशेषणं पृथक् अस्ति तो तं प्रति तत् साकांक्षम् अस्ति हेतुपदं, ततः मतुवेव नागमिष्यति। मतु कर्तव्यः इति कृत्वा तत्र एकं पदमेव वक्तव्यं, समासं कृत्वा वक्तव्यम् इति तात्पर्यं। तावद् अवगच्छन्तु। किं वक्तव्यं? साध्याभाववद वृत्तित्ववद् हेतुमान् अयं पक्षः। साध्याभाववद वृत्तित्ववान् हेतुमान् अयं पक्षः। सम्यक् नु? साध्याभाववद् अवृत्तित्ववद् तत् सहैव वक्तव्यमिति, किन्तु स्पष्टतायै भवन्तः अकारं वदन्ति न वदन्ति इति ज्ञातुं न शक्नोमि इदानीम्। तावत् स्पष्टता अपि कर्तुं न शक्यते। दकारे दकारोत्तरवर्ती अकारः अस्ति न वा, सहैव सर्वं फट् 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 वदति। किं? साध्याभाववद् इति वदन् अस्ति। साध्याभाववद वृत्तित्ववद् हेतुमान् अयं पक्षः। एवम् अकारः तत्र श्रावणीयः नु। सम्यक् इदमभूत्। इदानीं भवद्भिः वत् वत् इति वारद्वयम् उच्यते, सम्यक् एव अस्ति तत्र अभूत्। यतोहि साध्याभाववद् अवृत्तित्ववद् वाण्यः अस्ति, सः हेतुः अस्ति, तो अवृत्तित्ववद् हेतुमान् अयं पक्षः इति भवद्भिः उक्तम्। इदानीं साध्यम् एकवारं सङ्घटयतु। साध्यं साध्यो वह्निः, साध्याभावः वन्यभाववत् जलरदः, तत्र वृत्तिः मीनादि। वृत्ति पदार्थस्य अर्थो नावगम्यते वा? तावत् मौढ्यम् अस्ति यत् अस्माभिः 50 वारम् उक्तमस्ति। वृत्तिता उच्यते चेत् एवं वक्तव्यं, वृत्तिः उच्यते चेत् एवं वक्तव्यं। प्रतिवारम् इयं समस्या आगच्छति अस्ति। कथमेवं भवति? वृत्तिः मीनादि कथं स्यात्? मीनादौ कथं स्यात्? वृत्तिः इत्युक्ते किम्? वृत्तिः इत्युक्ते किम्? गतं। वृत्तिः इत्युक्ते किम्? रेवु, वर्तमानं रेवु। रेवु एम जे स्थाने एम रेवु એટલે वृत्ति। तो वृत्तिः इति उच्यमाने तस्य उत्तरं किं स्यात्? जलरद वृत्तिः कः? किं वक्तव्यं? मीनादीनां वा मीनः? किं वक्तव्यं? मीनः। तो जलरद वृत्तिः इत्युक्ते रेवु। जलरद रेवु मीन मीन હું બોલવા માંગસ તું? પૂતના પેટનો થયો હતી તો હું કે સ્થિતિ જલરદ સ્થિતિ મીન जलरद कदाच शब्द जलरद में स्थिति मीन के जलरद में स्थिति मीन नहीं हूँ क्या मांगो तो वृत्ति એટલે મેં સ્થિતિ અર્થ કીધો વૃત્તિ એટલે શું થાય વૃત્તિ એટલે શું થાય સ્થિતિમાન સ્થિતિમાન 50 વાર કીધું રેવા વાળો 1000 વાર હું બોલું વાળોના અર્થ ખબર પડે કે નહીં ભંગ્યા સલાવ એક ને એક વાત 50 વાર કેવરાવો वृत्ति એટલે જે રેવા વાળો પદાર્થ એને વૃત્તિ કહેવાય સ્થિતિ ને તારો બાપ સ્થિતિ વાળો જે હે એને વૃત્તિવાન તો હવે વૃત્તિ ही બોલશું એનો મતલબ રેવા વાળો તો એ કોણ હે मीनादी मीन के मीन નો બાપ मीनादो मीनादी नाम बोलो हो તમે मीनादो बोले क्यारे मीनादी नाम बोले फर्म है के नहीं कहे रेवा वाळो तो गुजराती तो आवड़े के नहीं रेवा वाळो तो मीन थाय के मीनादी ना बाप थाय बधा मीन मीन तो मीनादो थाय रेवा वाळो मीनादो नहीं तो પછી અંડમંડ શાલા હરામીઓ ભાન વગર ના અકલ મઠા 50 કીધું ને કીધું વૃત્તિ મતલબ રેવા વાળો આનથી ગુજરાતી હવે બધું હું તમને કરી શીખવાડું જો તમે હજી વૃત્તિમાન કરો વૃત્તિ જ્યારે પૂછું ત્યારે ગોટો કરે પાછું એવું નહીં એકવાર કર્યું
साध्य साध्याभावः वन्यभाववत् तत्र वृत्तिः मीनादिः मीनादिः अवृत्तिः धूमावृत्ति नो अवृत्तित्वं अवृत्तित्ववत् धूमः अस्ति न अवृत्तित्ववत् धूमः तो अवृत्ति इत्युच्यमाने धूमः आगतः न वा तो साध्याभाववद् अवृत्ति हेतुमान् अयं पक्षः तथा वक्तुं शक्यते न वा साध्याभाववद् वृत्ति साध्याभाववद् अवृत्ति कः अस्ति धूमः अस्ति अवृत्तित्वं धूमे अवृत्तित्ववत् धूमः अवृत्तित्ववद् हेतुमान् अयं पक्षः इति भवद्भिः उच्यमानम् अस्ति किन्तु अत्र अवृत्ति कः अभूत् धूमः हेतु अभूत् न वा अवृत्ति धूमः अभूत् अवृत्ति धूमवान् अयं पक्षः इति वक्तुं न शक्यते वृत्ति अवृत्तित्ववत् एवमेव वक्तव्यं तथा कश्चन नियमः अस्ति वा अवृत्तित्ववत् अवृत्तित्ववान् कः अस्ति अवृत्तित्वान् धूमः अवृत्ति कः अस्ति धूमः तथा एव वदतु साक्षात् तत्र अवृत्ति पदार्थस्य एव तत्र अन्वयः क्रियताम् हेतोः इदानीं किं स्यात् व्याप्तेः किं लक्षणमस्ति अवृत्तित्वम् त्व अपाकरोतु त्व प्रत्ययम् अपाकरोतु किम् अभूत् वृत्ति तावदेव उक्त्वा तत्र अग्रे योजयतु तदेव भविष्यति यतो अवृत्ति हेतुरेव भविष्यति अवृत्तित्ववद् वदतु अवृत्ति वदतु अत्र तथा मतु प्रत्ययस्य तथा नास्ति तदर्थः न कल्पनीयः एवं न तत् अन्यदस्ति मतु प्रत्ययानन्तरं यदि त्व आयाति चेत् प्रकृत्यर्थातिरिक्तं न बोधयति अत्र तथा नास्ति अत्र त्व अनन्तरं मतुः अस्ति अवृत्तित्वमत् हेतु इति अस्ति अतः तन्न्यायः अत्र न प्रवर्तते तस्य विषयं नास्ति इदानीं विषयः नास्ति इदानीम् अवृत्तित्ववद् यः अस्ति तदेव अवृत्तिः अस्ति हेतु अवृत्ति कः स्यात् हेतुः स्यात् अवृत्तित्ववान् कः स्यात् हेतुः स्यात् तो अवृत्ति तावदेव उक्त्वा अनन्तरं तत्र तेन सह समासः कर्तव्यः हेतुपदार्थस्य किं स्यात् इदानीं पूर्वपक्षव्याप्ति घटितपरामर्शः स्यात् चेत् परामर्शस्य कः आकारः स एव वक्तव्यः अवगतं न वा किं स्यात् इदानीं साध्यस्य स्थाने साध्यं हेतुः स्थाने हेतुः पक्षस्य स्थाने पक्षः सम्यक् इदं पूर्वपक्ष घटित परामर्शः अयं परामर्शः पूर्वपक्ष व्याप्ति घटित परामर्शः इदानीं सिद्धांत व्याप्ति घटित परामर्शः कः स्यात् हेतु व्यापक साध्य हेतु व्यापक इदानीं साध्यं मास्तु साध्य निरूपिता व्याप्ति किम् अस्ति साध्य व्याप्ति हेतुमान् अयं पक्षः इति आसीत् साध्यं वारं वारं किमर्थम् उच्यमानम् अस्ति यतोहि व्याप्तेः पूर्वं तत्र साध्यं लिखितमासीत् अत एव इदानीं व्याप्तेः स्थाने व्याप्तेः लक्षणम् उच्यते चेत् तत्र अग्रे साध्यं तु स्थितमेव अस्ति इति कृत्वा वारं वारं साध्यम् उच्यमानम् अस्ति भवता किन्तु तत्र साध्यं किं साध्यपदं किमर्थम् आसीत् साध्य निरूपिता व्याप्ति इति तस्य तात्पर्यमस्ति किन्तु इदानीं यदि व्याप्तिः साक्षात् उच्यते चेत् तत् साध्य निरूपिता अग्रे साध्य सामानाधिकरणम् आगमिष्यत्येव तदेव साध्यं मास्तु त्यजतु व्याप्ति विशिष्ट पक्षधर्मता ज्ञानं परामर्शनं व्याप्ति वदतु पुनः पक्षधर्मता योजयतु व्याप्ति पक्षधर्मतायाः यद् मेलनमस्ति तदेव परामर्शः वदतु ततः सिद्धान्त व्याप्ति घटित परामर्शः वक्तव्यः हेतु व्यापक साध्य सामानाधिकरण्य हेतुमानः पक्षः साध्य सामानाधिकरण्य हेतु साध्य सामानाधिकरण्यं वद हेतुमान
नावगतं साध्य सामानाधिकरण्यं कुत्र गमिष्यति साध्य सामानाधिकरण्यं धूमे अस्ति तो भवद्भिः तु तत्र अभेदेन अन्वयः कर्तव्यः तो यः सामानाधिकरण्यम् अस्ति तद् धूमः अस्ति तथा नास्ति सामानाधिकरण्यं तु धूमे तिष्ठति धूमे वर्तते तो यः सामानाधिकरण्यं तद् धूमः तथा नास्ति अवृत्तित्व पूर्व लक्षणे तत्र साध्याभाववद् अवृत्तित्व धूमः इति वक्तुं शक्यते वा अवृत्तित्व नहीं अवृत्तित्ववद् इति वक्तुम्। अवृत्तित्ववद् धूम अवृत्तित्व धूम इति वक्तुं न शक्यते यतोहि अवृत्तित्व तु तद् धर्मः धूमे तिष्ठति तादृशः कश्चन धर्मः अस्ति अवृत्तिता भावरूपः तो तद् नास्ति अवृत्तित्ववद् धूमः स्यात् वा अवृत्ति धूमः स्यात् धूमेन सह अभेदः कर्तव्यः अस्ति नु तो अत्रापि तथैव कर्तव्यं नु तो वह्नि सामानाधिकरण्यं धूमे वर्तते तो वह्नि सामानाधिकरण्ये धूम इति वक्तुं न शक्यते अवगतं नु किं वक्तव्यम् सामानाधिकरण्यवद् हेतुमान् इति वक्तव्यं किं वक्तव्यं सामानाधिकरण्यवद् हेतुमान् इदानीं किं लक्षणं स्यात् परामर्शस्य आकारः कः स्यात् हेतु व्यापक साध्य सामानाधिकरण्यवद् हेतुमान् पक्ष इति स्यात् इदानीम् अत्रापि तत् भवद्भिः वत् योजितः सामानाधिकरण्यवत् इति योजितम् तत्रापि यथा अवृत्तित्ववद् हेतुः इति पूर्वमुक्तमासीत् पुनः तत्र भावप्रत्ययम् अपाकृतः तथा हेतु एव आगतः साध्याभाववद् अवृत्ति हेतुमान् इति कृतं तद्वत् अत्रापि कर्तव्यम् समानाधिकरणः हेतुः अस्ति सामानाधिकरण्यं हेतुः वर्तते किं समानाधिकरणः हेतुः अस्ति सामानाधिकरण्यं हेतुः वर्तते तो समानाधिकरण साध्य समानाधिकरणः इत्युक्ते साध्यं यस्मिन् अधिकरणे अस्ति तस्मिन्नेव अधिकरणे यः अस्ति सः समानाधिकरणः सः समानाधिकरणः समानाधिकरणस्य भावः सामानाधिकरण्यं तो सामानाधिक वृत्तेः भावः वृत्तित्वम् वृत्तेः भावः वृत्तित्वम् तो वृत्तिः यः भवति तत्र वृत्तिता तिष्ठति समानाधिकरणस्य भावः सामानाधिकरणं तो समानाधिकरणो यः भवति तत्र सामानाधिकरणं तिष्ठति तो सामानाधिकरण्यम् इति उच्यते चेत् सामानाधिकरण्यवत् इति वक्तव्यम् किन्तु यदि समानाधिकरणमेव साक्षात् उच्यते तो समानाधिकरणः कः स्यात् हेतु स्यात् हेतु पूर्वतः पश्यतु हेतु धूमः तद् व्यापकः साध्यं तत् समानाधिकरणः सामानाधिकरण्यं अवगतं न वा अतएव सामानाधिकरण्यवत् तदपि सत्यमेव सामानाधिकरण्यवत् धूमः इति वक्तुं सत्यमेव इदं सत्यमेव अस्ति किन्तु अत्र समानाधिकरण इति उक्तः हेतुमान् पक्ष इति वक्तव्यं तदानीं सिद्धान्त व्याप्ति घटित परामर्शः कः हेतु व्यापक साध्य समानाधिकरण हेतुमान् अयं पक्षः अवगतं न वा शुद्धम् स्पष्टमस्ति नु तत् स्पष्टं कर्तव्यम् इदानीं पुनः पूर्वपक्ष घटित व्याप्ति पूर्वपक्ष व्यतिरेक व्याप्ति घटित परामर्श इदानीं विचारणीयः व्यतिरेक व्याप्ति घटित परामर्श परामर्शस्य आकारः कः परामर्शस्य स्वरूपं किमिति विचारणीयम् इदानीं पश्यामः व्याप्तेः स्थाने तत् स्थापयतु व्यतिरेक व्याप्तेः किं लक्षणमस्ति साध्याभाव व्यापकी भूताभाव प्रतियोगित्वम् इदानीं योजयित्वा वदतु साध्याभाव व्यापकी भूताभाव प्रतियोगी प्रतियोगी हेतुमान् अयं पक्षः किं स्यात् प्रतियोगी हेतुमान् अयं पक्षः प्रतियोगी हेतुवत्वम् प्रतियोगी प्रतियोगित्वं चेत् प्रतियोगित्ववत् प्रतियोगित्ववत् प्रतियोगिता यतो हि धूमनिष्ठा हेतुनिष्ठा स्यात् प्रतियोगित्ववान् कः स्यात् हेतुः स्यात् एवमपि वक्तुं शक्यते सत्यं असत्यं न वदति सत्यमेव वदति किन्तु तदपेक्षया अत्र लाघवादि भावप्रत्यय वक्तव्य अनन्तरं मधु वक्तव्य तदपेक्षया साक्षात् तावदेव वदतु किं भविष्यति साध्याभाव व्यापकी भूताभाव प्रतियोगी हेतुमान् अयं पक्षः अभूत् न वा इदम् अयं परामर्शः कीदृशः अस्ति घटित परामर्शः अस्ति न वा इदानीम् अत्र साध्यस्य स्थाने साध्यं पक्षस्य स्थाने पक्षः हेतोः स्थाने हेतुः वदतु प्रतियोगी सम्यक् नोक्तं नु अन्य भाव व्यापकी भूता भाव
इति भवद्भिः उक्तम् अन्य भाव व्यापकी भूत अभाव कस्यचिदपि अभावः तत्र वक्तव्यं नु कस्य अभावः तो योजयित्वा वदतु भाव व्यापकी भूत धूमा भाव प्रतियोगी धूमवानयं परम्परा धूमवानयं परम्परा अबुध्न वा इदानीं सिद्धान्त व्याप्तोऽपि एवं सङ्घटयित्वा वदतु सङ्घटय्य वदतु धूम व्यापक ध्वनि समानाधिकरण धूमवानयं पर्वतः सम्यक् अबुध्न वा परामर्शस्य त्रयोऽपि आकाराः भवितुमर्हन्ति व्याप्तेः भेदात् लक्षणभेदात् वक्तुं शक्यते नु इदानीं पश्यतु किं वदति न्यायबोधिनिकारः व्यतिरेक परामर्शस्तु इत्युक्ते व्यतिरेक व्याप्ति घटित परामर्शस्तु वन्य भाव व्यापकी भूता भाव प्रतियोगी धूमवान् पर्वत इत्याकारः इदमेव भवद्भिः अपि उक्तं सम्यक् किं त्रयाणामपि तद् ज्ञातव्यं त्रयाणां परामर्शानां तद् ज्ञातव्यं कथं लक्षणं तद् आकारः सामान्यतया किं स्यात् पुनः पर्वतो वनिमा धूमात् इत्यस्मिन् स्थले सङ्घटय्य किं स्यात् इति उक्तवान् उभयं वक्तव्यम् इदानीं कः वदिष्यति षट् यतोहि षड् वक्तव्यं नु पूर्वं सामान्यतया वक्तव्यं पुनः तत् सङ्घटय्य वक्तव्यं पुनः सामान्यं वक्तव्यं तत्र सङ्घटय्य वक्तव्यं सामान्यं सङ्घटय्य इति क्रमेण आरभेत् प्रथमं तत् स्यात् पूर्वपक्षव्याप्ति घटितः द्वितीयः सिद्धान्तव्याप्ति घटितः तृतीयः व्यतिरेकव्याप्ति घटितः अवगतं पूर्वद्वय परामर्श तद् अन्वयव्याप्ति घटिताः इति वक्तुं शक्यते किन्तु तत्रापि भेदकरणाय पूर्वपक्ष सिद्धान्तव्याप्ति इति वक्तव्यम् अवगतं नु इदानीं वदतु क्रमेण पूर्वं सामान्यतः पुनः तदनन्तरं तद् सङ्घटय्य इत्युक्ते स्थलानुसारं पक्षस्थाने पक्ष इत्यादिकं कृत्वा वक्तव्यं वदतु सर्वे सहि वदतु साध्याभाववद्वृत्ति हेतुमानयं पक्षः वन्यभाववृत्ति धूमवानयं पर्वतः असत्यम् उक्तवान् भाववृत्ति अस्ति वा सावधानता अपेक्षते वै एवं न चलिष्यति पूर्वं पुनः वदतु एकत्रापि त्रुटिः नापेक्षते यदि त्रुटिः जाता चेत् तद् मान्यमेव अस्ति इति वक्तव्यम् किमर्थम् इदानीं सर्वम् अवगतं ध्यानेन शनैः वदतु अस्माभिः नोक्तं सर्व वदतु इति तु नोक्तं विचार्य क्षतिर्न स्यात् तद् तथा वक्तव्यं वदतु साध्याभाववद्वृत्ति साध्याभाववद् केचन वदन्ति પછી આવૃત્તિ न वक्तव्यम् एवं साध्याभाववद्वृत्ति अकारः तत्रैव योजनीयः अन्यथा किं वैशिष्ट्यं कथं वैयाकरणाः भवन्तः वदन्तु साध्याभाववद्वृत्ति हेतुमान् अयं पक्षः वन्यभाववद्वृत्ति धूमवान् अयं पर्वतः इदं कस्य अभूत् पूर्वपक्षव्याप्ति घटित परामर्शस्य स्वरूपम् अभूत् आकारः अभूत् सम्यक् अनन्तरं हेतु व्यापक साध्य समानाधिकरण हेतुमान् अयं पक्षः धूम व्यापक साध्य ध्वनि समानाधिकरण धूमवान् अयं पर्वतः इदं कस्य अभूत् सिद्धान्त व्याप्ति परामर्शस्य स्वरूपम् साध्याभाव व्यापकी भूता भाव प्रतियोगी हेतुमानयं पक्षः वन्य भाव व्यापकी भूत धूमा भाव प्रतियोगी धूमवान् अयं पर्वतः इदं व्यतिरेक व्याप्ति घटित परामर्शस्य स्वरूपम् अभूत् न एवं त्रीणि स्वरूपाणि अभूवन् न वा सम्यक् चलतु अग्रे तद् साध्याभावात् अवृत्ति हेतुमानः पक्षः अस्ति तत्र साध्यं किमर्थं द्विवारं न उक्तमिति न ज्ञातम् यतोहि साध्यनिरूपिता एव व्याप्ति अस्ति नु पुनः तत्र साध्याभावात् अवृत्तित्वं तो साध्या निरूपिता एव व्याप्ति अस्ति तद् आगतमेव साक्षात् साध्यम् उच्यमानमेव अस्ति भवता
लक्षणे साध्य व्याप्य हेतुमान् इति पूर्वमुक्तमासीत् नु मूले यदा लिखितमस्ति तत्र परा साध्य व्याप्य हेतुमान् अयं पक्षः तो तत्र व्याप्य हेतुमान् अयं पक्षः इत्येव न लिखितं यतोहि तत्र स्पष्टतया यत् साध्य निरूपिता व्याप्ति तद्वान् अयं हेतुः तद्वान् अयं पर्वतः इति बोधयितुं किन्तु यदा व्याप्तिः साक्षात् उच्यते तदानीं तु ज्ञातुं शक्यते एव अत्र साध्य निरूपिता व्याप्तिः अस्ति तत्र व्याप्तेः स्वरूपं नोक्तमासीत् केवलं व्याप्तिमान् इत्येव उक्तवान् व्याप्य इति शब्दस्य प्रयोगः कृतः तस्मात् किं निरूपिता व्याप्यः हेतुः इति जिज्ञासा जायते तदेव तत्र साध्यम् इति उक्तं साध्य व्याप्य हेतुमान् इति उक्तवान् किन्तु इदानीं यदि व्याप्तेः साक्षात् तद् लक्षणमेव उच्यमानमस्ति चेत् कुत्र दोषः साक्षात् व्याप्तेः लक्षणम् आगतं ज्ञातमेव साध्य निरूपिता व्याप्तिः अस्ति तत्र साध्याभावाधिकरण निरूपित वृत्तित्वम् अस्ति तत्र पुनः साध्य सामानाधिकरण्यम् अस्ति तत्र साध्याभाव व्यापकी भूताभाव प्रतियोगित्वम् सर्वत्र साध्यम् आगतमेव साध्य निरूपिता एव अस्ति इति ज्ञातम् अस्माभिः पुनः किमर्थं वारं वारं साध्य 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 इति वदेम अवगतं न अतएव साध्यम् इति न वक्तव्यम् अनेनापि नोक्तं न्यायबोधिनी कारण अन्यथा तो किं स्यात् साध्य साध्याभाव व्यापकी भूताभाव तत् स्यात् वन्य भाव तत् किम् अस्ति भै अरे वन्य भाव इति ज्ञातम् अस्माभिः ज्ञातं साध्य निरूपिता इयं व्याप्तिः अस्ति पुनः धूम यतो गमिष्यति अतएव वारद्वयं पौनरुक्तिभयात् नोक्तं पौनरुक्तिभयात् नोक्तम् अवगतं नु पौनरुक्त्यापत्तेः चलत् पदकृत्यमस्ति अन्वयव्यतिरेकिणो लक्षणम् आह अन्वयेति अन्वयव्यतिरेकी नो लक्षणम् अन्वय व्यतिरेकिणः लक्षणम् व्यतिरेकिणोर् लक्षणम् इति तत्र संशोधनं न कर्तव्यं यतोहि कश्चित् वदति यत् तत्र अन्वयी एक व्यतिरेकी एक पुनः द्वयम् अभूत् अन्वय व्यतिरेकिणो लक्षणं तत्र संशोधनं न कर्तव्यं नपुंसकलिङ्गप्रयोगः अस्ति अन्वय व्यतिरेकी इति षष्ठी रूपम् अन्वय व्यतिरेकिणः इति स्यात् अग्रे ल इति अस्ति अशिच इति प्रवर्तते ओकारे कृते लक्षणं कश्चित् रेफा वदति इति प्रतीयते रेफं वदति इति प्रतीयते चलतु अन्वयेति लक्षणम् अभूत् मूले किं लिखितमस्ति अन्वयेन व्यतिरेकेण तत्र अन्वयेन इत्यत्र तृतीयायाः अतएव अन्वय प्रयोज्य व्याप्तिमत् व्यतिरेक प्रयोज्य व्याप्तिमत् अन्वय व्यतिरेकी इति आगतम् सम्यक् चलत् तृतीयायाः प्रयोज्यत्वमर्थः साध्यसाधनयोः साहचर्यम् अन्वयः साध्यसाधनयोः साहचर्यं यदस्ति तदेव अन्वयः इत्युक्ते वह्निधूमयोः यः साहचर्यमस्ति तदेव अन्वयः वह्निभावधूमभावयोः यत् साहचर्यमस्ति तद् व्यतिरेकः अस्ति अवगतं न तदेव उच्यते अन्वय नाम किम् अन्वय इत्युक्ते किम् व्यतिरेक इत्युक्ते किम् अन्वय इत्युक्ते साध्य भावयोः भावपदार्थयोः यः साहचर्यमस्ति तद् अन्वयः अभावपदार्थयोः यः साहचर्यमस्ति तद् व्यतिरेकः साध्य साधनयोः साहचर्यम् अन्वयः तद् अभावयोः साहचर्यम् व्यतिरेकः तथा च अन्वय प्रयोज्य व्याप्तिमद् व्यतिरेक प्रयोज्य व्याप्तिमद् अन्वय व्यतिरेकी इत्यर्थः इति आगतं न वा मूलानुसारम् इदमागतं चलतु केवल व्यतिरेकिणी यदि व्याप्तिवारणाय अस्य पदकृत्यं कर्तव्यम् अरे भवद्भिः किम् उक्तम् अन्वय प्रयोज्य व्याप्तिमद् सति व्यतिरेक प्रयोज्य व्याप्तिमत्वम् अन्वय व्यतिरेकित्वम् यदि विशिष्टम् उक्त्वा यदि लक्षणं क्रियते चेत् अन्वय प्रयोज्य व्याप्तिमत्वम् विशिष्ट व्यतिरेक प्रयोज्य व्याप्तिमत्वम् अन्वय व्यतिरेकित्वम् इति आगतम् इदानीं यदि विशेषणं दलं किम् अस्ति अन्वय प्रयोज्य व्याप्तिमत्वम् व्याप्तिमत्वम् विशेषणं किम् अस्ति अन्वय प्रयोज्य व्याप्तिमत्वम् अयं मत् अनन्तरं तदा किम् अन्तः वदति त्व मत् विशेषणमस्ति वा त्वं विशेषणं मत्त्वं विशेषणमस्ति तत् स्पष्टं वदतु मत्त्वम् अन्वय प्रयोज्य व्याप्तिमत्वम् अस्ति न इदं विशेषणम् यदि अपाक्रियते चेत् लक्षणं किं स्यात्
व्यतिरेकप्रयोज्यव्याप्तिमत्वम् अन्वयव्यतिरेकित्वम् कुत्र अतिव्याप्तिः स्यात् व्यतिरेक केवलं व्यतिरेके केवलं अभिव्याप्ति किम् उच्यमानमस्ति भवता कुत्र अतिव्याप्तिः केवलं केवलं व्यतिरेकिणी व्यतिरेकिणी अतिव्याप्ति कथं तत्र व्यतिरेकप्रयोज्यव्याप्तिमान् अस्ति व्याप्तिमत्वं तत्र तत्र इति उक्तं चेत् मान् अस्ति इति कथम् उच्यते तत्र व्यतिरेकप्रयोज्य व्याप्तिमान् अस्ति तत्र तदेव नु तत्र व्यतिरेक तत्र इत्युक्ते केवल व्यतिरेकी हेतौ तत्र इत्युक्ते किम् केवल व्यतिरेकी हेतौ व्यतिरेकप्रयोज्य व्याप्तिमत्वम् अस्ति इति वक्तव्यम् व्याप्तिमत्वम् अस्ति इत्यतः तत्रापि लक्षणं गतं तदतिव्याप्तिवारणाय किं वक्तव्यम् अन्वयप्रयोज्य तदानीं किं लक्षणं स्यात् अन्वयप्रयोज्यव्याप्तिमत्वविशिष्ट व्यतिरेकप्रयोज्यव्याप्तिमत्वम् इदानीं तत्र अतिव्याप्तिः स्यात् न वा नैव स्यात्। कथं न स्यात् तत्र अन्वयप्रयोज्यव्याप्तिमत्वं नास्ति सम्यक् नु इदमेव अभूत् एवं वक्तव्यं प्रथमम् आपत्तिः पुनः तत्र विशेष न प्रथमं लक्षणं सामान्यतः लक्षणं पुनः यदि एकं पदम् पदकृत्याय अपाक्रियते चेत् तदानीं किं लक्षणम् इदानीं दोषः पुनः तद् वारणाय किं दलं देयते तदानीं च किं लक्षणम् इदानीं दीयमाने कथं वारणम् इदानीं पुनः कथं वारणम् अवगतम् एवं वक्तव्यं सर्वत्र अवगतम् इदानीं तस्य अभूत् इदानीं विशेष्यदलं किमस्ति व्यतिरेकप्रयोज्यव्याप्तिमत्वं तन्न दीयते चेत् लक्षणं किं स्यात् अन्वयप्रयोज्यव्याप्तिमत्वम् अन्वयव्यतिरेकित्वम् लक्षणं तावदेव अस्ति अन्वयव्यतिरेकित्वं लक्षणे नास्ति लक्षणं किं भवूत् चेत् तावदेव वक्तव्यम् अथवा तु पृथक् किम् अन्वयव्यतिरेकिणः लक्षणम् अभूत् एवं वक्तव्यम् अन्वयव्यतिरेकित्वं तत्र वक्तुं शक्यते दोषः नास्ति किन्तु मनसि तत् ज्ञातव्यम् इदं लक्षणं नास्ति लक्षणकुक्षौ प्रविष्टं नास्ति इदं लक्ष्यमस्ति तद् भिन्नं भिन्नम् इति ज्ञातव्यम् अन्यथा अविवेकभ्रष्टानां भवति विनिपातः शतमुखः विवेकः कर्तव्यः लक्ष्यं किं लक्षणं किम् इति अवगतं न वा तो इदानीं कुत्र अतिव्याप्तिः स्यात् केवलान्वयिनी अतिव्याप्तिः स्यात् सम्यक् उक्तं तद् अतिव्याप्तिवारणाय कथम् अतिव्याप्तिः स्यात् तत्र अन्वयप्रयोज्यव्याप्तिमत्वम् अस्ति इत्यतः अतिव्याप्तिः स्यात् तद्वारणाय विशेष्यदलम् उपादेयम् विशेषदलम् उपादेयं ग्राह्यं वा तदानीं किं लक्षणं स्यात् अन्वयप्रयोज्यव्याप्तिमत्वविशिष्ट व्यतिरेकप्रयोज्यव्याप्तिमत्वम् जातं न वा इदं लक्षणम् अभूत् इदानीं तत्र अतिव्याप्तिः कथं न स्यात् तत्र व्यतिरेकप्रयोज्यव्याप्तिमत्वं नास्ति सम्यक् नु अदेव इदं लक्षणं स्वीकर्तव्यं विशेष्य विशेषणदल विशिष्टं विशेषण विशिष्टं विशेषं स्वीकर्तव्यं सम्यक् नु चलति इदानीं लक्षणम् अभूत् अन्ततो गत्वा निष्कृष्टं लक्षणं किम् अन्वयप्रयोज्यव्याप्तिमत्वविशिष्ट व्यतिरेकप्रयोज्यव्याप्तिमत्वम् अन्वयव्यतिरेकिणो सम्यक् नु अन्वयव्यतिरेकिणो लक्षणम् अभूत् न वा सम्यक् चलतु इदानीं केवलव्यतिरेकिणी अतिव्याप्तिवारणाय अन्वयेनेति केवलान्वयिनी व्यभिचारवारणाय व्यतिरेकेणेति तथा च अन्वयव्याप्ति रूपदर्शितैव अन्वयव्याप्ति उपदर्शिता कुत्र उपदर्शिता व्याप्तेर्लक्षणे व्याप्तिः निरूपणावसरे पदकृत्ये एव तत्र व्याप्तिः उपदर्शिता तत्र सङ्घटनमपि कृतमासीत् वैपरीत्ये यत्र कर्तव्यमासीत् तत्र पुनः पर्वतो धूमवर्णे तत्र अतिव्याप्तिरस्ति न वा इत्यपि दृष्टं नातिव्याप्ति इति उक्त्वा सर्वं समाप्तम् अतएव अन्वयव्याप्तिः उपदर्शिता अन्वयव्याप्तेः किं लक्षणं तदस्माभिः ज्ञापितं इदानीं व्यतिरेकव्याप्तिः पदकृत्यकार्येण क्वचिदपि इदानीमपि उल्लेखिता नास्ति इदानीं तस्य वर्णनं कर्तव्यं सः तु न जानाति यत् भवन्तः न्यायबोधिनीं पठित्वा मां पठिष्यति न्यायबोधिनीं पठित्वा मां पठिष्यति इति तु वयं न जानाति तदेव सः लिखति व्यतिरेकव्याप्तिश्च साध्याभावव्यापकी भूताभाव प्रतियोगित्वम् इति आगतम्
इति आगच्छति चलतु तदुक्तं व्याप्य व्यापक भावो हि भावयोर्यादृगिष्यते भावयोः इत्युक्ते भावपदार्थयोः वह्निधूमयोः पुनः तत्र तत्र यत् साध्य हेतु स्यात् तद् वक्तव्यम् इदानीम् इदं स्थलमपि पर्वतो वह्निधूमः तदेव गृह्यते भावपदार्थे भावयोः वह्निधूमयोः साध्यसाधनभावः यादृगिष्यते व्याप्य व्यापक भावः यादृगिष्यते इत्युक्ते धूमे व्याप्यत्वं वह्नौ व्यापकत्वम् एवमिष्यते तो व्यतिरेक व्याप्तौ तस्य वैपरीत्यं कर्तव्यं वदतु किम् उक्तवान् तयोरभावे तयोः इत्युक्ते भावपदार्थयोः अभावे इत्युक्ते वह्निभावे धूमभावे च वह्निभाव धूमभावयोः तयोरभावयोः विपरीतः प्रतीयते इत्युक्ते धूमाभावः व्यापकः वह्निभावः व्याप्यः सम्यक् नु चलतु अन्वये साधनं व्याप्यं साध्यं व्यापकमिष्यते अन्वये साधनं व्याप्यं साधनम् इत्युक्ते हेतु लिंगम् एकमपि साध्यानां हेतु लिंगम् साधनं नपुंसकलिङ्गे हेतु पुल्लिङ्गे लिंगं नपुंसकलिङ्गे इति ज्ञातव्यम् अवगतं नु चलतु साधनं व्याप्यं व्यापकं साध्यं व्यापकमिष्यते साध्यं व्यापकमिष्यते साध्यं व्यापकत्वेन इष्यते व्यापकं साध्यम् इष्यते अन्यथा इत्युक्ते अभावे व्यतिरेक व्याप्तौ अन्यथा इत्युक्ते व्यतिरेक व्याप्तौ यतोहि तत्र अन्वय व्याप्तौ आसीत् नु अन्वये साधनम् इति उच्यमानम् अन्यथा यदि अन्वय व्याप्तिः नास्ति का व्यतिरेक व्याप्तिः स्यात् व्यतिरेक व्याप्तौ साध्याभावः व्याप्यः साधनाभावः व्यापकः व्यापकः साधनात्ययः अत्ययः इत्युक्ते अभावः साधनस्य अत्ययः इत्युक्ते अभावः इत्युक्ते साधनाभावः व्यापकः साध्याभावः व्याप्यः इति इदानीं पुनः अग्रे वदतु अन्वयमात्रव्याप्तिकं केवलान्वयी यथा मूलमस्ति वदतु यथा मात्र व्याप्तिकं केवलान्वयी इत्युक्ते किं लक्षणम् अभूत् केवलान्वयिनः व्याप्ति इदमभूत् न मात्रपदाधितमागतम् यतोहि मूले कुत्रापि न लिखितं व्यतिरेक व्यतिरेक प्रयोज्य व्याप्ति शून्यत्वं तथा तु लिखितं नास्ति केवलम् अन्वय व्याप्तिकम् अन्वय मात्र व्याप्तिकम् इत्येव उक्तम् किन्तु मात्रपदेन तदर्थः आगतः इत्युक्ते अन्वय प्रयोज्य व्याप्तिमान् एव भवति तदानीमेव इत्युक्ते व्यतिरेक प्रयोज्य व्याप्ति शून्यत्वम् अपेक्षते अवगतं न अतएव पुनः तदानीं यत् निष्कृष्टं लक्षणं वदामः तदानीं पुनः मात्रपदं न योजयामः यतोहि मात्रपदस्य यत् तात्पर्यमासीत् तदस्माभिः शब्दशः उक्तम् मात्रपदं व्यावर्तनाय आसीत् नु कस्य व्यावर्तनाय व्यतिरेक प्रयोज्य व्याप्तिमत्वस्य व्यावर्तनाय आसीत् अतएव तद् मात्रपदं पुनः नोच्यते अवगतं न वा अन्वय मात्र व्याप्तिकं केवलान्वयी यथा घटः विधेयः प्रमेयत्वात् पटवत् यथा घटो विधेयः प्रमेयत्वात् पटवत् अत्र कथं व्यतिरेक व्याप्तिर्नास्ति कथम् अन्वय मात्र व्याप्तिकम् अत्र कथम् अत्र व्यतिरेक व्याप्तिः साध्याभाव भूताभाव प्रतियोगित्वम् साध्यः अविधेय साध्यम् अविधेयत्वम् साध्याभावः अविधेयत्वाभावः साध्याभावः एव प्रसिद्धः अविधेयत्वाभावः क्वचिदपि न मिलति कथं न मिलति यतोहि अविधेयत्वं सर्वत्र विद्यमानत्वात् यतोहि अस्माभिः यद् वाक्यम् अर्धमुच्यमानम् अस्ति तत्रैव केवलं पूरणीयम् अस्ति तत्र पञ्चमी षष्ठी मा योजयतु सत्यं विचार्य वदतु किं वक्तव्यं यतोहि अभिधेयत्वं सर्वेषु यतोहि अभिधेयत्वम् अभिधेयत्वाभावः धर्तुं न शक्यते यतोहि अभिधेयत्वं वदतु सर्वत्र वदतु अस्ति कः वदिष्यति सर्वत्र अस्ति सर्वत्र अस्ति सर्वत्र अस्ति सर्वत्र अस्ति
किम भावा करो विद्यते आगे तुम बता। एक झापड़ मार के सर्वत्र अस्ति। गंड बंड बोलो हो तो किम अभिधेयत्वं सर्वत्र अस्ति। केवल अभिधेयत्वम् अस्मत् भवद्भिः केवलं पूर्णीयमासीत् तदापि अशुद्धम् उक्तम् सर्वत्र अस्ति अथवा केवलान्वयी अस्ति यतोहि अभिधेयत्वं केवलान्वयी अस्ति। तो केवलान्वयी इत्यपि वक्तुं शक्यते यतोहि केवलान्वयित्वं नाम किम् सर्वत्र अन्वय मात्र व्याप्तिकम् व्यतिरेक व्याप्तिषु केवलान्वयी अन्यदस्ति एतो कृते लिंगं त्रिविधं तत् केवलान् तन्नोच्यते अस्माभिः केवलान्वयी ज्ञापितमासीत् नु केवलान्वयी पदार्थाः केचन सन्ति सर्वत्र विद्यमानत्वं केवलं तो कथं न वदति भाई तावती मूर्खता अस्ति भवत्सु यद् वक्तुमेव न शक्यते पाठितमस्ति पुनः शतवारं तो किम् अभूत् तत्र केवलान्वयी भिन्नः अत्र केवलान्वयी भिन्नः पण्डितजी अत्र लिंगस्य त्रैविध्यं प्रतिपादितमस्ति तत्र एकः लिंगं केवलान्वयी अस्ति तत्र यद्यपि तत् तारतम्यम् अस्ति उभयोः किन्तु तत्र केवलान्वयित्वम् इति सर्वत्र विद्यमानत्वम् इति कृत्वा प्रमेयत्वं केवलान्वयी अस्ति अभिधेयत्वं केवलान्वयी अस्ति वाच्यत्वं केवलान्वयी अस्ति उक्तमासीत् नु तो किम् उच्यमानमस्ति भवद्भिः नावगतम् अवगम्यते नु केवलान्वयित्वं नाम सर्वत्र विद्यमानत्वम् यदि लिंगस्य तद् यदि पृच्छामः द्वितीयं लिंगं यदस्ति केवलान्वयी तस्य किं लक्षणं चेत् तद् वदतु अन्वयमात्र व्याप्तिकम् केवलं अवगतं न वा भ्रमः न कर्तव्यः स्पष्टता पृथक् पृथक् स्थापनीयम् तत्र केवलान्वयी ह्रस्व अस्ति लिंगम् इति उच्यते चेत् तत्रापि केवलान्वयी इति पदार्थः अस्ति चेत् दीर्घः अन्यथा नपुंसकलिङ्गं स्यात् चेत् यदि अभिधेयत्वं केवलान्वयी ह्रस्व एव स्यात् तदा ह्रस्वेन दीर्घेन तस्य ज्ञानं न भविष्यति किन्तु भवद्भिः स्पष्टता कर्तव्या एव मनसि अभिधेयत्व पदार्थः कीदृशः अस्ति केवलान्वयी यतोहि सर्वत्रापि विद्यते अत एव तस्य अभावः धर्तुं न शक्यते पुस्तकमस्ति तत् सर्वत्र न विद्यते अत्र पुस्तकाभावः इति वक्तुं शक्यते अत एव पुस्तकं यदस्ति तत् केवलान्वयी नास्ति सर्वत्र विद्यमानत्वं तस्य नास्ति अत्र कुत्र विद्यमानमस्ति अत्र अस्ति अत्र कुत्र विद्यमानत्वम् अत्र कुत्र विद्यमानत्वम् अस्ति नास्ति नु इति कृत्वा पुस्तकं केवलान्वयी अस्ति न वा सम्यक् तो सर्वत्र विद्यमानत्वम् अथवा एवं वदतु यस्य अभावः धर्तुं न शक्यते तद् केवलान्वयी यस्य अभावः धर्तुं न शक्यते सः केवलान्वयी पुस्तकस्य अभावः धर्तुं शक्यते अत्र पुस्तकाभावः अस्ति किन्तु अभिधेयताभावः धर्तुं न शक्यते अभिधेयताभावः धर्तुं न शक्यते यतोहि सर्वत्र अभिधेयत्वं वर्तते कुत्र भवद्भिः धर्तुं शक्यते न शक्यते क्वचिदपि तो किम् अभूत् इदानीं किं वक्तव्यम् यस्य अभावः न केवलान्वयी इति वक्तव्यं किन्तु यदि परिष्कृष्ट निष्कृष्ट भाषया यदि वक्तुम् इच्छामः चेत् किं वक्तव्यम् इत्युक्ते तात्पर्यं भवद्भिः पूर्वं तद् ज्ञायताम् किं सर्वत्र विद्यमानत्वम् इत्युक्ते यस्य अभावः एव नास्ति क्वचित् एवमेव नु यस्य अभावः धर्तुं न शक्यते इत्युक्ते तस्य अभावः क्वचित् धर्तुमेव न शक्यते सर्वत्र विद्यते इत्युक्ते घटाभावः धर्तुं शक्यते घटाभावः धर्तुं शक्यते नु घटः अतएव घटः केवलान्वयी नास्ति अभावस्य प्रति घटाभाव इत्यत्र अभाव प्रतियोगिकः अस्ति घटः अस्ति तो अयम् अभावः अयं घटः अभावस्य प्रतियोगी भवितुम् अर्हति अभावस्य अतएव सः केवलान्वयी नास्ति पटः अभावस्य प्रतियोगी भवितुम् अर्हति न वा अतएव सः केवलान्वयी नास्ति यः अभावस्य कदाचिदपि प्रतियोगी न भवति तदेव केवलान्वयी वक्तव्यं परिष्कृष्टं निष्कृष्टं वक्तव्यमस्ति यस्य अभावः धर्तुं न शक्यते सः केवलान्वयी इत्युक्ते कश्चन पदार्थः तादृशः अस्ति यः कदाचिदपि अभावस्य प्रतियोगी एव न भवति अभाव इत्युक्ते अत्यन्ताभावः अन्यभावः प्राग्भावेन किमस्ति अत्र
अत्यन्ताभावस्य कदाचिदपि यः प्रतियोगी न भवति सः केवलान्वयी इति वक्तव्यं किं वदतु अत्यन्ताभावस्य यः कदाचिदपि प्रतियोगी भवितुं नार्हति सः केवलान्वयी इत्युक्ते अत्यन्ताभावस्य यः अप्रतियोगी अस्ति स एव केवलान्वयी अत्यन्ताभावात् प्रतियोगित्वं केवलान्वयित्वम् इति लक्षणं निष्पन्नं न वा किं लक्षणम् अभूत् अत्यन्ताभावः प्रतियोगित्वं केवलान्वयित्वम् इत्युक्ते अत्यन्ताभावस्य यः अप्रतियोगी अस्ति सः केवलान्वयी अस्ति अभिधेयत्वम् अस्ति सः अत्यन्ताभावस्य प्रतियोगी अस्ति वा अप्रतियोगी अस्ति यदि अभिधेयत्वाभावः धर्तुमेव न शक्यते यदि अस्माभिः अभिधेयत्वाभावः स्वीक्रियते चेत् तत्र अभावस्य प्रतियोगी अभिधेयत्वम् अभूत् इति वक्तुं शक्यते किन्तु तादृश अभावः तु धर्तुं न शक्यते अत एव अभावस्य प्रतियोगी कदाचिदपि अभिधेयत्वं न स्यात् अभावस्य इत्युक्ते अत्यन्ताभावस्य अप्रतियोगी एव सर्वदा स्यात् तदेव अत्यन्ताभावः प्रतियोगित्वम् अभिधेयत्वे गतम् वाच्यत्वे गतम् प्रमेयत्वे गतम् अतएव ते सर्वे केवलान्वयी पदवाच्याः अवगतं नाम इदानीं केवलान्वयित्वं नाम किम् अत्यन्ताभावः प्रतियोगित्वं केवलान्वयित्वम् अभूत् न वा इदं लक्षणम् अभूत् किन्तु इदानीं भवन्तः विचारयन्तु कश्चित् अवशिष्यते वा एवं लक्षणं क्रियते चेत् अव्याप्तिः क्वचित् अस्ति अतिव्याप्तिः क्वचित् अस्ति अतिव्याप्तिः क्वचित् भवति वा अतिव्याप्तिः पश्यतु क्वचित् अतिव्याप्तिरस्ति वा घटे लक्षणं गमिष्यति नैव तत्र घटः केवलान्वयी अस्ति न वा नास्ति तत्र लक्षणं न गच्छेत् इति तथा अपेक्षितमस्ति किन्तु इदानीं पश्यतु गच्छति न वा कथम् अत्यन्ताभावः प्रतियोगित्वम् अत्यन्ताभावस्य अप्रतियोगी घटः अस्ति वा नास्ति यतोहि घटाभावः अत्र अस्ति इदानीं कर्तुं शक्यते तत्र अस्ति सर्वत्र अस्ति यत्र घटः स्यात् तत् पार्श्वे एव स्यात् तस्य अभावः अतएव केवलान्वयी सः नास्ति अवगतं न इदानीं विचारयतु अधिव्याप्ति नास्ति क्वचित् लक्षणसङ्गमनं कथं भवितुमर्हति इति ज्ञातं इदानीं लक्षणं स्पष्टमस्ति यदि सन्देहः लक्षणे अस्ति चेत् अग्रिमः ग्रन्थः नागमिष्यति अतएव अत्र स्पष्टं कर्तव्यं स्पष्टः अस्ति ग्रन्थः चलो इदानीम् अग्रे वर्धामहे तो इदानीं यथा घटः भूतले वर्तते संयोग संबंधेन पटः क्वचित् स्यात् तल्पे स्यात् भवन्तः इदानीं तल्पे सन्ति पञ्चपात्र इदानीं भूमौ सन्ति पञ्चपात्राणि भूमौ सन्ति न इति कृत्वा सर्वेपि तत्र इत्युक्ते पञ्चपात्रस्य वृत्तिः पञ्चपात्रस्य स्थितिः कुत्र अस्ति भूमौ अस्ति तो पञ्चपात्रः वृत्तिः पदार्थः अस्ति न वृत्तिः इति पदं व्युत्पत्तिवैचित्र्येण कदाचित् स्थितिपरमपि भवति कदाचित् स्थितिवान् परकोऽपि भवति अतएव तथा न एकवारं तत्र ज्ञापितं यद् वृत्ति इत्युक्ते स्थितिमान् चेत् सर्वत्र तदेव भवतु तथा नास्ति इदानीं यथा पञ्चपात्रस्य वृत्तिः कुत्र अस्ति तत्र वृत्तिः इत्युक्ते स्थितिः कुत्र अस्ति इति आगतं किन्तु अत्र वृत्तिः कः भूतले वृत्तिः कः तत्र वृत्तिशब्दः वृत्तिमान् परकः अवगतं न वा तो सम्यक् इदानीं पञ्चपात्र घटः वृत्तिः पदार्थः अस्ति न वा यतोहि सः क्वचित् वर्तते क्वचित् तस्य स्थितिः वर्तते अतएव सः वृत्तिः भवान् अपि वृत्तिपदार्थः यतोहि भवान् अपि क्वचित् भवतामपि क्वचित् स्थितिः वर्तते अतएव भवान् वृत्तिः स्थितिमान् सम्यक् न एवम् आकाशं कुत्र तिष्ठति आकाशं सर्वत्र तिष्ठति सर्वत्र तिष्ठति
आकाश सर्वत्र तिष्ठति एवमुच्यते वा अत्र आकाश स्थितमस्ति इति एवं व्यवहारो भवति वा मम शिरसि आकाशं स्थितमस्ति इति उच्यते वा व्याप्तमस्ति अरे कुत्र वृत्तिः अस्ति कुत्र वृत्तिः कुत्र तस्य स्थितिः अस्ति वा क्वचित् घटस्य भूतले स्थितिः अस्ति इति कृत्वा घटः वृत्तिः पदार्थः गगनस्य क्वचित् स्थितिः अस्ति नास्ति अतएव गगनः अवृत्तिः पदार्थः इति नैयायिकानां सिद्धान्तः राद्धान्तः गगनः अवृत्ति पदार्थः अवगतं न इत्युक्ते गगनं क्वचिदपि न तिष्ठति गगनस्य स्थितिः क्वचिदपि न वर्तते सर्वत्रापि गगनाभावः अस्ति क्वचिदपि न तिष्ठति चेत् सर्वत्र गगनाभावः अस्ति इति आगतं क्वचिदपि गगनं नास्ति अतः यदि घटः अस्ति तस्मिन् गगनम् अस्ति एव खलु किं वदामः गगनम् इत्युक्ते आकाशम् आकाशं तो घटाकाशं तो तत्र घटे स्थितमस्ति इति तु नोच्यते नु गगनम् अस्मिन् जगति नास्ति इति अहं न वदामि सत्ये ध्यानं दातव्यम् आकाशः क्वचित् तिष्ठति वा न तिष्ठति क्वचिदेव न तिष्ठति क्वचिदपि न तिष्ठति क्वचित् तिष्ठति क्वचित् सर्वत्र तिष्ठति क्वचिदेव न तिष्ठति सर्वत्र तिष्ठति सर्वत्र तिष्ठति गगनः तिष्ठति अत्र भूतले गगनम् अस्ति इति व्यवहारो भवति वा यथा भूतले घटः यतोहि घटः तत्र वर्तते घटे भूतले इति कृत्वा भूतले घटः इति व्यवहारो भवति यदि भवान् किं वदति गगनं सर्वत्र तिष्ठति चेत् भूतले गगनम् अस्ति इति व्यवहारो भवति वा इत्युक्ते तत्र गगनं नास्ति इति वार्ता नास्ति गगनं तु अस्ति एव किन्तु तस्य स्थितिः क्वचिदपि नास्ति अतएव सः अवृत्तिपदार्थः तो गगनं क्वचित् गगनस्य क्वचिदपि स्थितिर्नास्ति गगन अवृत्तिः अस्ति इत्युक्ते गगनाभावः सर्वत्र अस्ति गगनं नास्ति इति नोच्यते अत्र ध्यानं दातव्यं गगनाभावः अत्र गगनम् अस्ति इति उच्यते वा इत्युक्ते गगनाभावः अस्ति आगतं न वा अत्र घटः अस्ति तथैव घटाभावः अस्ति अत्र गगनमस्ति अत्र अस्ति क्वचिदपि अस्ति क्वचिदपि नास्ति तथैव सर्वत्र तस्य अभावः तो गगनाभावः सर्वत्र मिलति न वा अवगतं गगनं नास्ति इति अस्माकं तात्पर्यं नास्ति अस्माभिः गणितमस्ति पृथिव्याः द्रव्येषु नव्यद्रव्येषु तस्य गणना अस्ति किन्तु क्वचिदपि तत् नास्ति इत्युक्ते क्वचिदपि स्थितित्वेन तत् नास्ति क्वचिदपि तस्य स्थितिर्नास्ति इत्युक्ते गगनाभावः सर्वत्र इति आगतं न वा तो गगनाभावः सर्वत्र विद्यमानत्वमेव केवलान्वयित्वं तो गगनाभावः अपि केवलान्वयी गगनाभावः अपि तत् स्वीक्रियते गगनाभावः केवलान्वयी इति नैयायिकानां सिद्धान्तः गगन अवृत्तिपदार्थः क्वचिदपि न तिष्ठति यदि तिष्ठति चेत् वृत्तिः यथा घटः वृत्तिः अस्ति इत्युक्ते स्थितिमान् अस्ति तथैव यतोहि तिष्ठति सः गगनं क्वचिदपि न तिष्ठति अतएव सः स्थितिवान् नास्ति इत्युक्ते अवृत्तिः अस्ति वृत्तिः नास्ति अवगतं न वा नावगतं वृत्तिमान् अवृत्ति इत्युक्ते किं न वृत्तिमान् वृत्तिमान् नास्ति स्थितिमान् नास्ति इति अवृत्तिः गगनम् अभूत् न वा अभूत् इत्युक्ते गगनं क्वचिदपि न तिष्ठति इत्युक्ते सर्वत्र गगनाभावः वर्तते इत्येतावता किम् आगतं गगनाभावः केवलान्वयी गगनाभावः केवलान्वयी तद् सिद्धान्ते एव अस्ति गगनाभावः केवलान्वयी यथा अभिधेयत्वं केवलान्वयी तथा तद् लक्ष्यमेव अस्ति यथा अभिधेयत्वम् अस्य लक्षणस्य लक्ष्यमस्ति तथैव गगनाभावोऽपि लक्ष्यमस्ति तत्र लक्षणेन गन्तव्यं यदि न गमिष्यति चेत् अव्याप्तिदोषः भवतां लक्षणे दोषः अवगतं न वा इदानीं भवद्भिः परिष्कृतं किं लक्षणं भवद्भिः उक्तम्
अत्यन्ताभावस्य यः अप्रतियोगी भवति स एव केवलान्वयी इति भवतां तात्पर्यम्। तो गगनाभावः तथा अस्ति वा? नास्ति। कथम्? अत्यन्ताभावस्य प्रतियोगी कः? गगनम्। अरे भाई केवलान्वयी पदार्थः यः भवति तद् अत्यन्ताभावस्य अप्रतियोगी इति वक्तव्यम्। यदा अभिधेयत्वम् अस्ति तो अभिधेयत्वं केवलान्वयी पदार्थः अस्ति, सः अत्यन्ताभावस्य अप्रतियोगी अस्ति। गगनाभावः केवलान्वयी अस्ति, गगनं केवलान्वयी नास्ति, गगनाभावः केवलान्वयी अस्ति। तो अत्र अत्यन्ताभावस्य अप्रतियोगी कः अभूत्? अभूत् वा? अभूत् वा? गगनाभाव अत्यन्ताभावस्य अप्रतियोगी यद् यद् भवति तत् तत् केवलान्वयी। अभिधेयत्वमपि लक्ष्यं किम् अस्ति तद् ज्ञातव्यम्। अनन्तरं लक्षणं कुत्र गच्छति न गच्छति इति द्रष्टव्यम्। लक्ष्यं किम् अस्ति भवताम्? अभिधेयत्वं, प्रमेयत्वं, वाच्यत्वं। वाच्यत्वम् अभिधेयत्वं सम एकमेव। अभिधेयत्वम् उच्यते वा शक्यं वाच्यत्वं शक्यत्वम् इत्युक्ते प्रमेयत्वम् अभिधेयत्वम् उभयमपि किमस्ति? केवलान्वयी अस्ति। तदेव गगनाभावोऽपि केवलान्वयी अस्ति, तदपि लक्ष्यमेव अस्ति। इदानीं लक्षणं सर्वत्र गच्छति न वा इति द्रष्टव्यम्। अभिधेयत्वे लक्षणं गच्छति यतोहि अभिधेयत्वम् अत्यन्ताभावस्य अप्रतियोगी अस्ति इति कृत्वा अत्यन्ताभावात् प्रतियोगित्वम् अभिधेयत्वे गतं लक्षणसमन्वयः अभूत्। एवमेव प्रमेयत्वेपि अभूत्। अभिधेयत्वाभावः अत्यन्ताभावः प्रतियोगित्वं प्रमेयत्वे अस्ति इत्यतः प्रमेयत्वं केवलान्वयी लक्षणसमन्वयः अभूत्। अभूत् न वा? इदानीं गगनाभावः सः अत्यन्ताभावस्य अप्रतियोगी अस्ति न वा इति वक्तव्यम्। भावस्य अप्रतियोगी अत्यन्ताभावस्य अप्रतियोगी नास्ति। कथम्? कस्य अत्यन्ताभावस्य प्रतियोगी एव गगनाभावः अस्ति। अत्यन्ताभावस्य प्रतियोगी गगनाभावः अस्ति। अत्यन्ताभावः एतादृश यथा घटाभावः अस्ति, घटस्य अत्यन्ताभावः तस्य प्रतियोगी घटः, तथैव भवद्भिः उच्यमानमस्ति प्रतियोगी गगनाभावस्य। कस्य अभावस्य प्रतियोगी गगनाभावः अस्ति? गगनाभावस्य प्रतियोगी गगनो भवति वा गगनाभावो भवति? तर्हि गगनाभावस्य अत्यन्ताभावः न मिलति। गगनाभावस्य अत्यन्ताभावः न मिलति। तद् गगनाभावस्य अत्यन्ताभावो न मिलति। यदि गगनाभावस्य अत्यन्ताभावः यदि उच्यते इत्युक्ते गगनाभावः यदि स्वीक्रियते तदानीं गगनाभावः प्रतियोगी स्यात्, किन्तु गगनाभावः तु धर्तुं न शक्यते। अतएव गगनाभावः अत्यन्ताभावस्य किम् अभूत्? प्रतियोगी नास्ति, अप्रतियोगी नास्ति। अप्रतियोगी नावगतम्। एतद् यदि एवं विलम्बः भवति चेत् अस्माभिः अवगम्यते, भवद्भिः नावगतम्। यतोहि विलम्बः न भवति। यदि स्पष्टं यस्य मनसि जायते तद् मुखेनैव ज्ञायते, अनेन स्पष्टीकृतम्। इदानीं रेखा नागता कस्यचिदपि मुखे। पश्यतु, गगनाभावः केवलान्वयी अस्ति न वा? केवलान्वयिनः किं लक्षणमस्ति? तत्र संघटते न वा इत्येव वक्तव्यमस्ति। अत्यन्ताभाव प्रतियोगित्वं भवद्भिः न ज्ञातं किम् अस्ति। अतएव मया प्रागपि उक्तम्, इदं लक्षणं यदि न ज्ञायते चेत् अग्रिमः ग्रन्थः न लगिष्यति। भवद्भिः उक्तमासीत् अस्माभिः लक्षणं ज्ञातं, ज्ञातं चेत् तत्र सङ्घटयतु भय। घटः प्रमेयत्वम् अस्ति, सः केवलान्वयी पदार्थः अस्ति, केवलान्वयी अस्ति प्रमेयत्वं। तर्हि अत्यन्ताभावः एव तस्य नास्ति, मतलब अत्यन्ताभावस्य अप्रतियोगी एव अस्ति। तर्हि प्रमेयत्वाभावः क्वचित् धर्तुं न शक्यते। अतएव अत्यन्ताभावस्य अप्रतियोगी एव अभूत्। सम्यक् न वा? किम्? अत्यन्ताभावस्य अप्रतियोगी एव प्रमेयत्वम् अभूत् इत्यतावता तत् केवलान्वयी पदार्थः इति ज्ञातम्। तथैव गगनाभावः सङ्घटयतु।
गगनाभावस्य अत्यन्ताभावः एव नाम अस्ति नास्ति गगनाभावस्य अत्यन्ताभावः एव नास्ति इत्युक्ते गगनाभावः एव नास्ति अत एव अत्यन्ताभावस्य अप्रतियोगी अभूत् गगनाभावः अभूत् इति कृत्वा तत् किम् अभूत् केवलान्वयः अभूत् केवलान्वयः अभूत् गगनाभावः एव नास्ति इत्युक्ते गगनाभावः सर्वत्र वर्तते तो गगनाभावः न स्यात् गगनाभावः न स्यात् यदि स्यात् चेत् तत् प्रतियोगित्वं गगनाभावे स्यात् किन्तु तादृश यतो गगनाभावः सर्वत्र अस्ति तदेव अप्रतियोगी एव गगनाभावः लक्षणसमन्वयः अभूत् इति भवद्भिः उक्तम् किन्तु गगनाभावः प्रतियोगी कदा स्यात् यदा तदा तस्य अभावः क्रियते तदानीं गगनाभावः इत्युक्ते गगनाभावस्य अत्यन्ताभावः तदेव यदि योजयित्वा गगनाभावः तर्तुं न शक्यते इति भवद्भिः उक्तं तदेव अप्रतियोगी गगनाभावः इति उक्तं गगनाभावः किं स्वरूपः भवति गगनस्वरूपः नास्ति वा गगनस्य सत्ता एव नास्ति वा अस्ति तो तर्तुं शक्यते नु यथा प्रमेयत्वाभावः अस्ति सः धर्तुं न शक्यते यतोहि प्रमेयत्वाभावः नास्ति प्रमेयत्वमेव वर्तते तथैव अत्र एवं न द्रष्टव्यं गगनाभावः सर्वत्र अस्ति गगनाभावः न स्यात् एवं न वक्तव्यं गगनाभावः अस्ति किम् इति तु पश्यतु गगनम् अस्ति नु तो गगनं तु भवद्भिः स्वीक्रियमाणम् अस्ति नु सप्तसु पदार्थेषु आयाति नु सः तो अत्यन्ताभावः नास्ति गगनाभावस्य अत्यन्ताभावः नास्ति इति वक्तुं शक्यते गगनाभावः मिलति इति वक्तुं शक्यते नु गगनाभावः मिलति गगनाभावः गगनस्वरूपः मिलति गगनम् अस्ति एव अत्यन्ताभावस्य अप्रतियोगी गगनाभावः अभूत् अत्यन्ताभावस्य अप्रतियोगी गगनम् अभूत् अत्यन्ताभावः गगनाभावः तस्य अप्रतियोगी गगनाभावः अभूत् नैव प्रतियोगी एव पुनः स अभावः अपि धर्तुं शक्यते तदेव प्रतियोगी एव अभूत् इदानीं लक्षणस्य लक्षणे कः दोषः एव अव्याप्तिदोषः कः दोषः एव अव्याप्तिदोषः एव न अव्याप्तिरभूत् इदानीं तु दोषः आगतः गगनाभावे लक्षणम् अव्याप्तं किं कर्तव्यं परिष्कारः कर्तव्यः किमपि योजनीयम् अत्यन्ताभावः किं कीदृशः गृहीतः भवद्भिः इदानीम् अत्र गगनाभावः यस्य प्रतियोगी स्यात् तादृशः अत्यन्ताभावः कीदृशः गगनाभावः गृहीतः न अवगतं नु एतावत् इदानीं वारणं समस्या यदि नागता चेत् तस्य समाधानमपि नावगमिष्यते अतएव समस्या ज्ञाता न वा ज्ञाता इदानीं तद्वारणमपि पश्यतु कथं लक्षणं किमस्ति अत्यन्ताभावप्रतियोगित्वम् इदमस्ति अत्यन्ताभावः इदानीं किं गृहीतमासीत् अत्यन्ताभावः कः गृहीतः आसीत् तस्य आकारं किम् आसीत् गगनाभावः तस्य आकारः आसीत् तस्य प्रतियोगी एव गगनाभावः अस्ति अप्रतियोगी नास्ति इति कृत्वा अव्याप्तिः भवद्भिः प्रदर्शिता किन्तु इदानीं तत्र लक्षणं किमपि उपादीयते तत्र अत्यन्ताभावः प्रतियोगित्वमध्ये अत्यन्ताभावे विशेषणं दीयते अत्यन्ताभावः कीदृशः तत्र विशेषणं दीयते एतावत् अत्यन्ताभावः स्यात् चेत् तस्य अप्रतियोगी तत् केवलान्वयी इति वक्तव्यं कीदृशः अत्यन्ताभावः स्यात् किं भवद्भिः किमपि तथा ज्ञातुं शक्यते वा कथं तस्य वारणं स्यात् एवं यत्नः कर्तव्यः येन अत्यन्ताभावपदेन गगनाभावः धर्तुं न शक्यते तदा यत्नः कर्तव्यः यतोहि गगनाभावः अत्यन्ताभावपदेन धर्तुं शक्यते चेत् तस्य प्रतियोगी एव स्यात् गगनाभावः अव्याप्तिः पुनः स्यात् अतएव अत्यन्ताभावे तथा किमपि कर्तव्यं येन अत्यन्ताभावपदेन गगनाभावः नागच्छेत् तदर्थम् अत्यन्ताभावः कीदृशः इति चेत्
तत्र वृत्तिवत् अत्यन्ताभावः अपेक्षते। वृत्तिवत् अत्यन्ताभावात् प्रतियोगित्वम्। वृत्तिवत् तस्य अनुविषय तस्य अन्वयः कुत्र? अत्यन्ताभावः। प्रतियोगिनी न कर्तव्यः। अत्यन्ताभावः कीदृशः अपेक्षते? वृत्तिवत् अपेक्षते, स्थितिवत् अपेक्षते। सम्यक् नु? इदानीं गगनाभावः प्रतियोगी एव अस्ति इति भवद्भिः आपत्तिदानाय उक्तमासीत्। तो कः अभावः गृहीतः आसीत्? गगनाभावः गृहीतः आसीत्। इदानीम् अत्यन्ताभावः वृत्तिमत् अपेक्षते। तो कः अत्यन्ताभावः गृहीतः आसीत्? गगनाभावः तद् वृत्तिमान् यदि अस्ति चेदेव तद् धर्तुं शक्यते। स गगनाभावः भावः किं स्वरूपः अस्ति? गगनस्वरूपः स वृत्तिमत् अस्ति वा? आवृत्ति आवृत्ति अस्ति। गगनम् आवृत्ति इति पूर्वमेव अस्माभिः ज्ञापितं कथम् आवृत्ति। तो अत्यन्ताभावः इदानीं यद् भवद्भिः स्वीकृतं, कः भावः स्वीकृतः? भावः। सः वृत्तिमत् अस्ति वा आवृत्तिमत् अस्ति? आवृत्तिमत् अस्ति। वृत्तिमत् नास्ति। एतावदेव तात्पर्यं। किमस्ति तत् तात्पर्यं? वृत्तिमत् अस्ति, नहीं अवृत्तिमत् अस्ति। वृत्तिमत् अस्ति न वा? नास्ति। तो नास्ति वदतु, अवृत्तिमत् अस्ति, तत् किम् उत्तरम् अभूत्? वृत्तिमत् अस्ति नास्ति। अत्यन्ताभावः वृत्तिमत् अपेक्षते। तदेव धरतु, तदेव स्वीकरोतु, तदेव गृह्णातु। घटाभावः यथा गृह्णातु। यतोहि तद् वृत्तिमान् अस्ति न वा? घटाभावः तु स्वरूप सम्बन्धेन भूतले तिष्ठति। तो वृत्तिमान् अत्यन्ताभावः तस्य प्रतियोगी अप्रतियोगी गगनाभावः भूत् न वा? अत्यन्ताभावपदेन गगनाभावः इदानीं धर्तुं न शक्यते। यतोहि विशेषणं दत्तं वृत्तिमत् अत्यन्ताभावः अपेक्षते। अयं यद् अत्यन्ताभावः दोषदानाय अस्माभिः गृहीतः आसीत् गगनाभावः, स वृत्तिमत् नास्ति। लक्षणे तु अस्माभिः उक्तं वृत्तिमत् अपेक्षते। अवगतं न वा? किम् अवगतम्? यद् अत्यन्ताभावः भवति स वृत्तिमत् एव अपेक्षते। यदि वृत्तिमत् नास्ति तर्हि स न धर्तुं शक्यते। गगनाभावः यदस्ति, गगनाभावः तत्र लक्षणसमन्वयं करोतु। गगनाभावे इदानीम् अत्यन्ताभावपदेन गगनाभावः धर्तुं शक्यते? न शक्यते। कथम्? तद् वृत्तिमत् नास्ति। वृत्तिमत् नास्ति, तदेव तद् धर्तुं न शक्यते। वृत्तिमत् अत्यन्ताभावः अपेक्षते। वृत्तिमत् अत्यन्ताभावः धरतु घटाभावः। तत् प्रतियोगी अप्रतियोगी अप्रतियोगित्वं लक्षणसमन्वयः अभूत् न वा? प्रमेयत्वे पश्यतु, प्रमेयत्वे समन्वयः भवति न वा? अत्यन्ताभावः कस्य धर्तुं शक्यते? वृत्तिमत्। अस्य तु अत्यन्ताभावः प्रमेयत्वाभावः एव धर्तुं न शक्यते। वृत्तिमत् विनैव दोषः नास्ति। वृत्तिमत् उच्यमाने तत्र दोषः नास्ति। अत्यन्ताभावः वृत्तिमत् अत्यन्ताभावः घटाभावः, तस्य प्रतियोगी अप्रतियोगी प्रमेयत्वम्, अप्रतियोगित्वं समन्वयः अभूत्। प्रमेयत्वाभावः धर्तुं शक्यते वा? नहीं। प्रमेयत्वाभावः यतोहि क्वचिदपि नास्ति। दोषः सर्वत्र लक्षणसमन्वयः अभूत्। दोषः अपगतः। इदानीं केवलान्वयित्वं नाम किम्? प्रतियोगित्वम्। इदमागतम्। इदानीं क्वचिदपि आपत्तिरस्ति वा? पश्यतु, इदं ज्ञातं स्पष्टमस्ति चेदेव तद् किम् अग्रिमः दोषः वदामि, अग्रिमं दोषं वदामि। यदि न स्पष्टं चेत् अत्र एतावदेव अस्ति। कः समयः? 8:00। इदानीं समापयामि। एकं दोषं दत्वा समाधानं कृत्वा समापयामि। किन्तु एका जिज्ञासा अस्ति। किं? यत् गगनं तु सर्वत्र अस्ति इति न प्रतीयते न वा? प्रतीयते। कथं? प्रतीतेन किं भवति? लोकेपि यथा જેમ કે આપણે કહીએ કે ભાઈ भवतां मनसि यदस्ति गगनं व्याप्तमस्ति इति तात्पर्यमस्ति। भूतले गगनम् इति व्यवहारः लोके न दृश्यते, नापि नैयायिकैः क्रियते। घटेपि गगनम् अस्ति इति व्यवहारो न भवति, पुस्तके गगनम् अस्ति इति व्यवहारो न भवति, अत्र उत्पीठिकायां गगनम् अस्ति इति व्यवहारो न भवति, कुत्र गगनम् अस्ति इति व्यवहारः भवति। व्यवहारः कथं भवति? तस्य स्वरूपं भिन्नम् अस्ति। गगनमिति नोच्यते, किन्तु खाली जग्या अस्ति इति उच्यते न, तत् गगनमेव न वा?
नहीं तथा एवं न वक्तव्यं वस्तुतः वदतु व्यवहारं भवति न खाली जग्यया किमपि न भविष्यति ખાલી જગ્યા છે ટૂંકમાં ગગન ન કે ખાલી ગુજરાતીમાં ઘટમાં જે ખાલી જગ્યા છે એમ ન કે तो खाली जग्या है यूं है रिक्तम अस्ति तद ગગન છે ને બીજું તો. तथा न नहीं तथा तत्र यदि एवम् अस्ति खाली जग्या इत्युक्ते गगनं चेत् तथापि व्यवहारेण भवितव्यं गगने घटे गगनम् अस्ति इति व्यवहारेण भवितव्यं यदि खाली जग्याया एव आकाशत्वं नाम किं खाली जग्यात्वम् आकाशत्वम् इति यदि लोके अस्ति पुनः तदेव अस्ति चेत् यथा खाली जग्या घटे अस्ति तथैव गगनमपि घटे अस्ति तथा व्यवहारेण भवितव्यं किन्तु तथा व्यवहारो न भवति इत्येतावता किम् आगतं तथा नास्ति भवद्भिः तत् भ्रमः एव कृतः अस्ति नावगतम् यदि एवमस्ति चेत् एवं व्यवहारः स्यात् संस्कृते कथं गुजराती भाषायां वदति चेत् संस्कृते कथं न वक्तुं शक्यते भै यथा घटाकाश मठाकाश इति उच्यते हाँ किन्तु तावत् गुजराती भाषायां नोच्यते किम्? घटाकाश इति नोच्यते न खाली जग्या इत्येव उच्यते तो एवं नोच्यते भवद्भिः किम् उक्तं खाली जग्या इत्युक्ते आकाशं हा हा गगनं खाली जग्या इत्युक्ते गगनम् इति भवद्भिः उक्तं उक्तं तो खाली जग्या घटे अस्ति चेत् खाली जग्या गगनं घटे अस्ति इति कथं नोच्यते भवतु नाम नोच्यते किन्तु अस्त्येव खलु न वा? कथं खाली नहि नास्ति तथा वृत्तिः न स्वीकुर्वन्ति अत्र गगनम् अस्ति इति किं भूतले गगनम् अस्ति तथा व्यवहारः न भवति अस्माकं समाजे न भवति भवतां तत्र स्यात् किं कुर्मः नहि नैयायिकैः अभ्युपगम्यते नहि कश्चिदपि संस्कृत विद्वान् तथा अभ्युपगच्छति यद् भूतले घटे गगनः घटे गगनं कश्चिदपि व्यवहारो न करोति यदा घटाकाशमुच्यते तस्य किं कः विग्रहः घटस्थितम् आकाशम् इत्येव नहीं तथा तथा घटाकाशम् इत्युक्ते यद्यपि आकाशम् एकमेव अस्ति घटाकाशम् इति तद् भ्रमः एव अस्ति तद् औपाधिकः भेदः तत्र स्वीकृतः अवगतं न तद् घटाकाश इति तु प्रथमतः वक्तुं न शक्यते किन्तु औपाधिकं यदि अस्ति इति कृत्वा भवद्भिः घटाकाश गृहीतः चेत् किम् तस्य घटाकाशस्य अर्थः कः घटस्थितः आकाश इत्येव घटसम्बन्धी आकाश घटसम्बन्धी आकाश घटसम्बन्धी आकाश इत्युक्ते घटे स्थितः आकाशः इति न वक्तव्यं घटेन सह संयोगसम्बन्धेन यः सम्बन्धी वर्तते सः आकाशः गगनं यदस्ति तद् द्रव्यपदार्थः अस्ति पुनः घटोपि द्रव्यः अस्ति चेत् घटसम्बन्धी आकाशम् इति वक्तव्यं केन सम्बन्धेन तु संयोगसम्बन्धेन पुनः संयोगसम्बन्धेन तत्र वर्तते इति न वक्तव्यम् नावगतं संयोगसम्बन्धेन सम्बन्धी घटस्य सम्बन्धी आकाशम् इति वक्तव्यं घटे संयोगसम्बन्धेन आकाशः तिष्ठति इति न वक्तव्यं न हि कश्चित् वदति भवद्भिरपि न वक्तव्यं भूतले यथा संयोगसम्बन्धेन घटः एवम् उच्यते संयोगेन भूतले घटो वर्तते तथैव संयोगेन घटे आकाशं वर्तते तथा नैव दृश्यते व्यवहारः क्वचिदस्ति अवगतं घटाकाशः इत्यस्य किं तात्पर्यं तदपि वदितं स्यात् वदितमेव स्यात् वदितम् उदितं स्यात् तद् वकारस्य सम्प्रसारणं स्यात् उदितं सम्यक् केन स्यात् तो आकाशः वचस्वपि तत्र अस्ति वदधातु यजादिषु अस्माभिः तु न दृष्टः वदधातु स्यात् नहीं स्यात् किं स्याद्वादः अस्ति वा अयं अस्ति विद्याभवन् तत्र स्यात् कर्ता चलत् द्रष्टा नास्ति तत्र किन्तु कथम् उदितं स्यात् वदितमेव स्यात् तो आकाशस्य संयोगसम्बन्धेन क्वचिदपि तिष्ठति न वा आकाशं संयोगसम्बन्धेन क्वचिदपि तिष्ठति न वा संयोगेन क्वचिदपि न तिष्ठति क्वचिदपि संयोगेन सम्बन्धी वर्तते किन्तु संयोगेन तिष्ठति इति न वक्तव्यम् अवगतं न वा गगनाभावः सर्वत्र अस्ति इति आगतम् इत्येतावता केवलान्वयी गगनाभावः पुनः तत्र अव्याप्तिरभूत् यतोहि गगनाभावः यद् गगनाभावस्य अत्यन्ताभावः अस्ति गगनाभावः तस्य प्रतियोगी एव गगनाभावः अस्ति अत्यन्ताभावस्य अप्रतियोगी गगनाभावः नाभूत् इति कृत्वा अतिव्याप्तिः
अव्याप्तिः प्रदर्शिता तद्कारणाय परिष्काराकृत अत्यन्ताभावः वृत्तिवत् अत्यन्ताभावः अपेक्षते। तो गगनाभावः यः अत्यन्ताभावः भवद्भिः गृहीतः दोषदानाय सः अत्यन्ताभावः वृत्तिवत् नास्ति। यदि गगनाभावः गगनस्वरूपः सः वृत्तिवत् नास्ति इत्येतावता गगनाभावः वृत्तिवत् नाभूत् सः भावः धर्तुं न शक्यते। कः भावः वृत्तिवत् घटाभावः यतो हि घटाभावः भूतलस्वरूपसम्बन्धेन तिष्ठति तदेव वृत्तिवत् अभावः अत्यन्ताभावः घटाभावः तत्प्रतियोगी घट अप्रतियोगी आकाश गगन अप्रतियोगित्वं गगने गगनाभावे गगने सम्यक् एतावता वारणम् अभूत्। इदानीम् अन्यत् किमपि भवद्भिः तथा ज्ञायते वा कश्चित् तादृशः पदार्थः स्यात् यः केवलान्वयी अस्ति? ईश्वरः अस्ति ईश्वरस्य न्यायं पठति नु भवान् किं विचार्य वक्तव्यम्? ईश्वरः निमित्तकारणमस्ति इति वदन्ति। ईश्वरः निमित्तकारणम् इति वदति उपादानकारणं नास्ति। यदि उपादानकारणम् इति वदेत् चेत् सर्वत्र ईश्वरः व्याप्तमस्ति सर्वत्र ईश्वरः अस्ति इति कृत्वा केवलान्वयी ईश्वरः स्यात्। किन्तु यत् निमित्तत्वेनैव स्वीकृतं केनचित् किं भृत्येन केनचित् भृत्येन गृहं निर्मितं किं स्यात् तस्य यः गृहं निर्माति तस्य किं स्यात् अभियन्ता कश्चित् अभियन्ता गृहं निर्मितवान् तृतीयां किं स्यात् अभियन्ता केनचित् अभियन्त्रा गृहं निर्मितं चेत् सः तस्मिन् गृहे व्याप्तमस्ति इति वक्तव्यं वा? तो तद्वदेव ईश्वरेणापि इदं निर्मितं निमित्तकारणं तत् भवतु नाम किन्तु तेन व्याप्तमस्ति इति न वक्तव्यम्। अत एव नैयायिकानां ग्रन्थे कदाचिदपि न वक्तव्यम् ईश्वरः सर्वत्र व्याप्तमस्ति। अवगतं तथा न वक्तव्यम्। उपादानकारणं घटे मृत्तिका उपादानकारणमस्ति। दिगभावः तथा गगनाभावः अपि केवलान्वयी अस्ति तथा दिगभावः अपि केवलान्वयी दिक् दिगभावः दिशः क्वचिदपि स्थितिर्नास्ति। अत्र दिशा तदपेक्षया अत्र पूर्वं किन्तु एतदपेक्षया अत्र परं तदपि स्थितिर्नास्ति। किं सम्यक् उक्तम् अन्तिमेव एतदपेक्षया एतत् पूर्वं किम् उक्तम्? दिग् यथा सर्वत्र स्थितिः क्वचिदपि नास्ति दिशा। इदानीं किम् उक्तम्? यथा अयमाश्रमः पूर्वस्यां दिशि इति वक्तुं न शक्यते। पूर्वस्यां दिशि इति वक्तुं केवलम् एवमेव वक्तुं न शक्यते। पूर्वस्यां दिशि अस्माकं भारतमस्ति पूर्वस्यां दिशि अस्माकं गृहमस्ति उच्यते एव किन्तु केवलं तावदेव वक्तुं न शक्यते। तावदेव वक्तुं न शक्यते कारणं किं वक्तव्यम्? अन्यत् तस्य अपरं यत् किमपि तावदेव उच्यते न अस्माकं गुजरातः कस्यां दिशि वर्तते? पश्चिमस्यां दिशि किन्तु भारतस्य पश्चिमस्यां दिशि ये तत्र पश्चिमदेशाः सन्ति तेन किं पुनः तत्तु अपेक्षाकृतम् अस्ति तत्तु स्वीकर्तव्यं किन्तु तेन तस्मिन् नास्ति इति तु वक्तुं न तथैव दिशः अपि स्थितिः क्वचित् न वक्तुं शक्यते। न कस्यचित् अपेक्षया तु वक्तुं शक्यते खलु सर्वापेक्षया तत्र नास्ति पूर्वत्वं मन्यता किन्तु कश्चिदपेक्षया किञ्चिदपेक्षया तु तत्र पूर्वत्वं स्यात् सर्वापेक्षया तत्र न स्यात् मास्तु तत्र पूर्वत्वं पश्चिमत्वं मास्तु किन्तु यत्किञ्चित् अपेक्षया तु भवति भवितुमर्हति पूर्वत्वम् अस्मिन् पूर्वत्वम् अस्ति अस्मिन् परत्वम् अस्ति अस्मिन् अपरत्वम् अस्ति इति उच्यते नु यत्किञ्चित् अपेक्षया सर्वापेक्षया तत्र पूर्वत्वं भवतु तथा अस्माभिः नोच्यते। तो तस्यां दिशि गुजरातः अस्ति न
दिशः स्थितिः तत्र तत्र कथमस्ति? अय्यो पकडितवान् किं पकडितवान् यद् अस्माभिः किम् उत्तरस्यां दिशि गुजराते उत्तरादिक् अस्ति इति व्यवहारः न भवति इति भवतां कथनमस्ति। सम्यक् उक्तं, सम्यगेव उक्तं। उत्तरस्यां दिशि गुजरात अस्ति, गुजराते उत्तरा दिक् अस्ति इति तु ज्ञायते न। इदानीं तु तस्य दिशः स्थितिरस्ति न वा इति विचारणीयमस्ति नु। दिशि किमपि तिष्ठति तेन अस्माकं वार्ता नास्ति। अभूत् न वा? किन्तु यदुच्यते यत् अस्मिन् पूर्वोत्तम अस्ति तद् आगतम् अस्मिन् पूर्वोत्तम अस्ति इति उच्यते न वा? अस्माभिः इदानीं भारतत्रयमपि उक्तं, तदपेक्षया पश्चिमोत्तम स्यात्, तदपेक्षया पूर्वोत्तम स्यात्, तद् आगतं एतावदेव आगतं, तथा व्यवहारो भवति। चलतु तद् भवतु नाम विचारः कर्तव्यः अत्रापि बहु सरलविषयः नास्ति, न सन्ति येन तथैव वक्तुं शक्नुमः। विचारः कर्तव्यः सर्वैः। ठीक, अन्येपि पदार्थाः अन्वेष्टव्याः, के केवलान्वयी न सन्ति। अवगतं? इदानीम् एकं पदार्थम् अहं वदामि, यथा हस्तस्य मम हस्तस्य दक्षिणहस्तस्य संयोगः कुत्र अस्ति? उत्पीठिकायाम्। अस्मिन् अधिकरणे उत्पीठिकायाम् अस्ति। अस्मिन्नेव अधिकरणे मम हस्तस्य संयोगाभावोऽपि वर्तते। संयोगाभावः अस्मिन् उत्पीठिकायां संयोगः अस्ति, हस्तसंयोगः उत्पीठिकायाम् अस्ति, संयोगः वर्तते उत्पीठिकायाम्। अस्मिन्नेव अधिकरणे संयोगाभावोऽपि वर्तते न वा? अत्र कुत्र संयोगः अस्ति? तत्र नास्ति। अतएव अभावः कुत्र वा? संयोगाभावः। अत्र संयोगाभावः अत्र वा अस्ति? एकः कश्चित् कपिः अस्ति, कपिः अवगम्यते? वानरः कश्चित् कपिः अस्ति, कस्मिंश्चित् वृक्षे सः स्थितः, कस्मिंश्चित् वृक्षे सः स्थितः। एकस्यां शाखायां सः स्थितः, अपरस्यां शाखायां कपिसंयोगाभावः अस्ति वा? कपिसंयोगः अस्ति, भावः अस्ति। मूले कपिसंयोगः अस्ति वा? कपिसंयोगाभावः अस्ति, कपिसंयोगाभावः। कपिसंयोगस्य यद् अधिकरणम् अस्ति तत्रैव कपिसंयोगाभावः मिलितः। पुनः यत्र कपिसंयोगः एव नास्ति तत्र तु कपिसंयोगः मिलिष्यत्येव। अवगतं न वा? यस्मिन् अधिकरणे वृक्षरूपं यत् सम्पूर्णम् अधिकरणमस्ति तस्मिन् कपिसंयोगः अस्ति, शाखावच्छेदेन। किमस्ति? कपिसंयोगः अस्ति। मूलावच्छेदेन कपिसंयोगाभावः अस्ति। यस्मिन् वृक्षरूपे अधिकरणे कपिसंयोगः आसीत् तस्मिन्नेव अधिकरणे कपिसंयोगाभावोऽपि मिलितः चेत् अन्यत्र यत्र क्वचित् कपिसंयोगः एव नास्ति तत्र तु कपिसंयोगाभावः सुतरां सिद्ध्यति। नावगतम्? तो संयोगाभावः यः अस्ति, कपिसंयोगाभावः, तत् सर्वत्र विद्यते न वा? तत्र एकं शाखायां नास्ति, तस्यामपि शाखायाम्। अत्र इदम् अन्यथा इयं शाखा अस्ति, तत्र कपिसंयोगाभावः मिलितः न वा? एतावत्स्थाने नास्ति। एतावदेव अपि तत्रापि अस्ति मध्ये तिष्ठति इति कृत्वा तत् सर्वं वच्छेदेन न तिष्ठति। कस्मिंश्चित् अधिकरणे यदा भवान् इदानीं तल्पे उपविष्टः न वा? इदानीं तल्पेन सह भवताम् अधिकरणं किम् अस्ति? तल्पः। तो भवतां संयोगः यः अस्ति सः तल्पे वर्तते। तो किं सर्वत्र अस्ति वा? तस्मिन्नेव अधिकरणे संयोगाभावोऽपि वर्तते न वा? तत्र संयोगस्य यद् अधिकरणमस्ति तत्र यदि संयोगाभावः अस्ति चेत् अत्र तु का कथा? अत्र तु अभावः स्यादेव, संयोगाभावः इति कृत्वा संयोगाभावः सर्वत्र मिलति। संयोगः यत्र अस्ति विचारयतु भय, संयोगः यत्र अस्ति तत्रापि यदि संयोगाभावः अस्ति, यत्र संयोगः एव नास्ति तत्र तु नैव मिलिष्यति। इति कृत्वा किम् आगतं? संयोगस्य अधिकरणेपि संयोगाभावः, अनधिकरणे तु भवत्येव। संयोगाभावः सर्वत्र वर्तते।
इति उक्त्वा संयोगाभावः कीदृशः अभूत्? केवलान्वयी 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 अभूत्। संयोगाभावः सर्वत्र मिलति इति कथं वक्तुं शक्यते? यावति स्थाने सः उपविष्टः अस्ति तत्र तु यथा कश्चित् लघूनि आसने उपविशति चेत् तत्र तु सः संयोगेन स्थितः, तत्र तस्य अभावः नास्ति। तस्य पार्श्वे तत्र तस्य किं स्यात्? संयोगाभावः अस्ति, स्यात् न। सर्वत्र कथं वक्तुं शक्यते? इदानीं मन्यतां कश्चित् जनः अत्र प्रकोष्ठे उपविष्टः, अत्र उपविष्टः, तत्र अभावः अस्ति, भवान् तत्र उपविष्टः, अत्र अभावः अस्ति नु भवतां, भवान् अत्र अस्ति, रामानुजे भवतां संयोगाभावः अस्ति न? तो मिलितः नु संयोगाभावः। संयोगाभावः मिलितः एव, सर्वत्र मिलितः इति कथं? सर्वत्रापि मिलितं नु। भवन्तः तल्पे उपविष्टाः सन्ति, तल्पे अपि भवताम् अभावः अस्ति न। अधिकरणं किम् अस्ति इदानीं भवतां? तल्पः अस्ति, तत् संयोगस्य अधिकरणमस्ति। तस्मिन्नेव अधिकरणे यदि संयोगभावः अस्ति चेत् अन्यत्र किं वक्तव्यम्? यदि कश्चित् आसने उपविशति चेत् तत्र संयोगाभावः नास्ति, आसने संयोगः एव अस्ति, तर्हि तस्य संयोगाभावः नास्ति इत्युक्ते तत्र किं लघु आसनम् अस्ति इति कृत्वा एतावत् आसनम् अस्ति, तस्मिन् उपरि कश्चित् एकः जनः उपविष्टः, मन्यताम् एवम् अस्ति, तथा अस्ति, स्थूलः अस्ति चेत् तस्य अधिकरणं किम् इति पृच्छामः चेत् किं वक्तव्यम्? तद् आसनमेव अस्ति इति वा? भूमिरपि अस्ति, भूमि अस्ति नु, तस्मिन्नेव भूमौ तस्य अभावः अस्ति न वा? अस्ति। आयाति नु। फिट्टं फिट् भविष्यति। नास्तु विचारयतु, किन्तु संयोगाभावः सर्वत्र मिलति। पिट्टं पिट्टं गुरेण संयोगाभावः मिलिष्यति। तो संयोगाभावः किम् अस्ति? केवलान्वयी अस्ति। इदानीं तत्रापि लक्षणेन गन्तव्यं, गन्तव्यं न वा? लक्षणं किम् अस्ति? वृत्तिमद् अत्यन्ताभावः प्रतियोगित्वम्। संयोगाभावः तादृशः अस्ति वा? वृत्तिमद् अत्यन्ताभावः प्रतियोगी संयोगाभावः अस्ति न वा? अत्यन्ताभावः इति पदेन इदानीं वृत्तिमद् अत्यन्ताभावः ग्रहीतव्यः। गृह्णातु। वृत्तिमद् अस्ति संयोगः, वृत्तिमद् संयोगः यथा वृत्तिमद् अत्यन्ताभावः, वृत्तिमद् अत्यन्ताभावः घटाभावः, तत्प्रतियोगी अप्रतियोगी संयोगाभावः, अप्रतियोगित्वं संयोगाभावः लक्षणं गतं न वा? लक्षण समन्वयः अभूत्। किन्तु वृत्तिमद् अत्यन्ताभावः, अत्र यदि अत्यन्ताभावः भवद्भिः तु घटाभावः गृहीतः, किन्तु यदि संयोगाभावः गृह्यते इत्युक्ते संयोगाभावस्य यदि अत्यन्ताभावः गृह्यते इत्युक्ते किं वदामः तस्य कृते? संयोगाभावः चेत् धर्तुं शक्यते न वा? संयोगाभावः किं स्वरूपः स्यात्? सः वृत्तिमदस्ति न वा? अस्ति। संयोगस्तु वृत्तिमदस्ति नु, अस्ति नु। यतोहि संयोगः अत्र एकस्मिन् अधिकरणे वर्तते। मूला शाखावच्छेदेन कपि संयोगो वर्तते, मूलावच्छेदेन मास्तु। अवगतं नु? तो वृत्तिमद् अत्यन्ताभावः धर्तव्यः। अत्यन्ताभावपदेन यदि घटाभावः गृह्यते चेत् तस्य अप्रतियोगित्वं तु तत्र गतं, किन्तु एवं लक्षणसमन्वयः न कर्तव्यः। सर्वत्र द्रष्टव्यं, सर्वेपि अभावान् गृहीत्वा द्रष्टव्यं। क्वचिदपि सर्वत्रापि सर्वाभावापेक्षया तत्र अप्रतियोगित्वमेव स्यात् इति वक्तव्यं। तो इदानीम् अस्माभिः अभावः गृहीतः संयोगाभावः, स च संयोगरूपः। पुनः संयोगाभावः यः अस्ति सद् वृत्तिपद् अस्ति न वा? अस्ति। पुनः संयोगाभावः धर्तुं शक्यते न वा? शक्यते नु। अभिधेयत्वाभाववत्तु नास्ति, यत् धर्तुमेव न शक्यते। यतोहि संयोगाभावः संयोग एव अस्ति। तो संयोगस्तु क्वचित् वर्तते नु, शाखावच्छेदेन वर्तते न कपि संयोगः। इदानीम् उदाहरणरूपेण कपि संयोगः एव गृह्णीमः, अन्यथा सर्वेपि संयोगाः धर्तुं शक्यते। संयोगाभावः सर्वत्र अस्ति। तो संयोगाभावः धर्तुं कथं शक्यते? तदेव तु धर्तुं तु शक्यते शाखावच्छेदेन, यतोहि कपि संयोगः अस्ति, अतएव धर्तुं शक्यते। संयोग अभिधेयत्वाभाववत् नास्ति नु।
अभिधेयत्वस्य अभावः यथा धर्तुं न शक्यते तथा तु नास्ति नु। तो संयोगाभावाभावः गृहीतः न वा सः वृत्तिमदस्ति न वा अस्ति तस्य प्रतियोगी कः अस्ति संयोगाभावः प्रतियोगित्वं कुत्र गतम् संयोगाभावे अप्रतियोगित्वं गतं वा अत्यन्ताभावस्य अप्रतियोगित्वं तत्र संयोगाभावे गतं न न गतम् किम् अभूत् इदानीम् अव्याप्ति अव्याप्तिरभूत् इदानीम् अस्याः अपि वारणं कर्तव्यम् वृत्तिमत् पददानेन न भविष्यति किं वक्तव्यम् किं वक्तव्यम् इदानीम् अत्यन्ताभावे इदानीम् इतोपि एकं विशेषणं देयम् येन अत्यन्ताभावपदेन संयोगाभावाभावः धर्तुं न शक्यते तादृशः यत्नः कर्तव्यः येन अत्यन्ताभावपदेन संयोगाभावाभावः धर्तुं न शक्यते तथा यत्नः कर्तव्यः विशेषणं देयम् अत्यन्त किं विशेषणं तत् स्वविरोधी अत्यन्ताभावः कीदृशः अपेक्षते स्वविरोधी अत्यन्ताभावः अपेक्षते किं स्वविरोधी अत्यन्ताभावः अपेक्षते स्वपदेन संयोगाभावं गृह्णातु स्वपदेन तद् विरोधी अत्यन्ताभावः गृहीतव्यः स्वपदेन कथं संयोगाभावः गृहीतः यद् केवलान्वयित्वेन विवक्षितः पदार्थः तदेव स्वपदेन गृहीतः केवलान्वयित्वेन विवक्षितः पदार्थः तदेव स्वपदेन गृहीतव्यः स्वपदेन संयोगाभावः तस्य विरोधी अत्यन्ताभावः गृहीतव्यः अत्यन्ताभावः भवद्भिः दोषदानाय कः गृहीतः संयोगाभावः सः संयोगाभाव विरुद्धः अस्ति वा संयोगाभावस्य पुनः संयोगाभावाभावस्य विरोधः अस्ति वा संयोगाभावस्य संयोगाभावाभावस्य विरोधः अस्ति वा यथा पश्यतु घटः अस्ति घटस्य घटाभावस्य च विरोधः वर्तते यदि उच्यते अस्मिन् प्रकोष्ठे घटः अस्ति तर्हि इदानीं कथञ्चिदपि वक्तुं न शक्यते यद् अस्मिन् प्रकोष्ठे घटो नास्ति इति वक्तुं न शक्यते इत्युक्ते घटाभावः अस्ति इति वक्तुं न शक्यते एकस्मिन् अधिकरणे घटो वर्तते घटाभावो वर्तते इति वक्तुं न शक्यते यतोहि उभयोः विरोधः घटः घटाभावस्य विरोधी घटाभावः घटस्य विरोधी तत्र मन्यताम् इदानीं घटः नास्ति इदानीं तत्र घटः अस्ति इति वक्तुं शक्यते यतोहि विरोधो अस्ति उभयोः घटस्य घटाभावस्य विरोधो अस्ति अवगतं न तद्वदेव अत्रापि अत्यन्ताभावः यः अस्ति तत् स्वविरोधी अपेक्षते भवद्भिः अत्यन्ताभावः दोषदानाय कः गृहीतः आसीत् संयोगाभावः तद् स्वविरोधी अपेक्षते स्वं नाम किं गृहीतमासीत् संयोगाभावः संयोगाभावस्य विरोधी अस्ति संयोगाभावाभावः अस्ति वा नास्ति विरोधः अस्ति इति भवद्भिः उच्यते कथं संयोगाभावः यत्र संयोगाभावः अस्ति तत्र संयोगाभावाभावः न भवति एकस्मिन्नेव शाखायां संयोगोऽपि वर्तते संयोगाभावोऽपि वर्तते एकस्मिन्नेव अधिकरणे अभावोऽपि संयोगाभावोऽपि आगतः संयोगाभावाभावोऽपि आगतः कथं विरोधः भवद्भिः वक्तुं शक्यते कुत्र विरोधः अस्मिन् प्रकोष्ठे घटः अस्ति चेत् घटाभावः वक्तुं न शक्यते अस्मिन् प्रकोष्ठे घटाभावः अस्ति चेत् घटः अस्ति इति वक्तुं न शक्यते किन्तु संयोगाभावाभावे तथा नास्ति यस्यां शाखायां कपि संयोगो वर्तते इत्युक्ते संयोगाभावाभावो वर्तते तस्यामेव शाखायां कपि संयोगाभावोऽपि वर्तते एकस्मिन् अधिकरणे यदि वस्तुद्वयं तिष्ठति चेत् तयोः विरोधः इति वक्तुं न शक्यते नावगतम् एतावता किम् आगतं संयोगाभावस्य संयोगाभावाभावस्य च विरोधो नास्ति यतोहि एकस्मिन्नेव अधिकरणे उभयमपि तिष्ठति विरोधः अस्ति वा यथा घटे घटाभावे अत्र उदाहरणेन प्रदर्शितं तत्र यथा विरोधः अस्ति तथा अस्ति तत्र तस्यां शाखायां संयोगो वर्तते तस्यामेव शाखायां विरोधः नास्ति अधिकरण कपिसंयोगस्य यद् अधिकरणमस्ति वृक्षः तस्मिन्नेव वृक्षे मूलावच्छेदेन कपिसंयोगाभावो वर्तते विरोधः नास्ति अत्यन्ताभावः इदानीं कीदृशः अपेक्षते स्वविरोधी अपेक्षते अत्यन्ताभावः किं गृहीतः संयोगाभावाभावः गृहीतः न संयोगाभावाभावः
गृहीतः कः गृहीतः संयोगाभावः इदानीं तत् स्वविरोधी अपेक्षा स्वपदेन संयोगाभावः तस्य विरोधी अस्ति सः नास्ति अतएव स्वविरोधी अत्यंत अभाव पदेन संयोगाभावः धर्तुं न शक्यते अवगतं न वा? अतएव किम् इदानीं अप्रतियोगित्वं तत्र गमिष्यति यतोहि संयोगाभावः मिलेत् चेत् तस्य प्रतियोगी संयोगाभावः स्यात् प्रतियोगित्वं संयोगाभावे स्यात् किन्तु तथा तु नास्ति इदानीं तद् अभावः एव धर्तुं न शक्यते कः अभावः धर्तव्यः पश्यतु स्वं नाम घटः तद्विरोधी अत्यन्ताभावः घटाभावः घटविरोधी अत्यन्ताभावः घटाभावः अस्ति न वा तत्प्रतियोगी घटः अप्रतियोगी संयोगाभावः अप्रतियोगित्वं संयोगाभावे इदानीं लक्षणम् अभूत् स्वविरोधी वृत्तिवत् अत्यन्ताभावः प्रतियोगित्वं केवलान्वयित्वम् अवगतं न वा? सम्यक् इदमेव निष्कृष्टं लक्षणमस्ति इदानीं क्वचिदपि दोषः नास्ति सम्यक् इदानीं सरलं पठतु न्यायबोधिनी एकवारम् इदानीं न्यायबोधिनीं न पाठयिष्यामि केवलं पठतु पठित्वा गच्छतु वदतु सरलं वदतु केवलान्वयिनो लक्षणमाह अन्वयेति व्यतिरेकव्याप्ति शून्यत्वे सति अन्वयव्याप्तिमत्वं केवलान्वयित्वम् अथवा केवलान्वयि साध्यकत्वं हेतोः केवलान्वयित्वम् साध्ये केवलान्वयित्वं चात्यन्ताभावः प्रतियोगित्वम् साध्ये यत् केवलान्वयित्वं तत् कीदृशं तस्य लक्षणं किम् अत्यन्ताभावः प्रतियोगित्वरूपं केवलान्वयित्वं चलतु अग्रे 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 तथा च अभावः प्रतियोगि साध्यकत्वं केवलान्वयि हेतोर्लक्षणम् पश्यतु उभयत्र तत् स्पष्टतां कुर्वन् अस्ति केवलान्वयि हेतोर्लक्षणम् इति वदन् अस्ति यतोहि केवलान्वयि इति हेतुः एकः अस्ति तस्य यत् लक्षणं मूले यदुक्तम् अस्ति अन्वयमात्रव्याप्तिकं तत् केवलान्वयि भिन्नः अस्ति तद् हेतोः लक्षणम् अस्ति लिङ्गस्य लक्षणम् अस्ति इदं यत् केवलान्वयि लक्षणम् अस्ति तद् भिन्नम् अस्ति यत्र ये अभिधेयत्वं प्रमेयत्वम् एते सर्वे अवगतं न वा इति भिन्नम् अस्ति इति ज्ञातव्यं केवलान्वयि पदेन भ्रमः न कर्तव्यः पृथक् पृथक् अवगन्तव्यं विवेकः कर्तव्यः चलतु तथा च अभावः प्रतियोगि साध्यकत्वं केवलान्वयि हेतोर्लक्षणम् उक्तं नु अन्यथा केवलान्वयिनः लक्षणम् इत्येव उक्तं किन्तु केवलान्वयिनः हेतोः लक्षणम् इत्युक्ते हेतुः कृते इदं लक्षणं तर्हि केवलान्वयिनः शुद्ध केवलान्वयिनः किं लक्षणम् अत्यन्ताभावः प्रतियोगित्वम् अभावः प्रतियोगित्वम् अत्यन्ताभावः प्रतियोगित्वम् चलतु पश्यतु फट् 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 एतच्च लक्षणं हेतोर्व्यतिरेकित्वे विसङ्गच्छते साध्यस्य केवलान्वयित्वादेव व्यतिरेकव्याप्तेः अभावात् अन्वयमात्रव्याप्तिकं केवलान्वयीति मूलकारोक्तं लक्षणमुपपन्नम् अत्यन्ताभावः प्रतियोगित्वं केवलान्वयित्वं न चात्यन्ताभावः यदि आक्षेप करे नचति नच इत्यनेन आक्षिपति किम् चात्यन्ताभावः प्रतियोगित्व रूप केवलान्वयित्वम् आकाशाभावे संयोगाभावे च व्याप्तमिति वाच्यम् आकाशाभावे संयोगाभावे च अव्याप्तम् अव्याप्तं न वा एतादृशं लक्षणं यतोहि तस्य संयोगाभावः धर्तुं शक्यते तत्र आकाशाभावः धर्तुं शक्यते अत्यन्ताभावपदेन तस्य प्रतियोगी एव आकाशाभावः संयोगाभावः अप्रतियोगिनाभूत लक्षणसमन्वयनाभूत अव्याप्तम् इति आपत्तिः प्रदर्शिता इदानीं समाधानं वदतु वदिष्यति स्वविरोधी वृत्तिमदत्यन्ताभावः प्रतियोगित्वस्यैव तदर्थत्वात् एकजातीय किं किम् स्वविरोधी वृत्तिमदत्यन्ताभावः आगतं नु कस्य कृते किं लक्षणं स्थापितम् इति स्पष्टी न कृतम् अनेन कस्य कृते किं केन व्यावर्तनं कस्य स्यात् किन्तु ज्ञानं तत्र मनसि स्थापनीयं यत् कस्य कृते किम् अस्ति सम्यक् नु स्वविरोधी मद अत्यन्ताभावः स्वविरोधी तदर्थत्वात् सम्यक् एकजातीय सम्बन्धेन सर्वत्र विद्यमानत्वं केवलान्वयित्वमिति न व्याहः सम्यक् वदतु समापयतु चलतु एतावदेव न्यायबोधिनीं पाठयिष्यामि श्वः ठीक इदम् अवगतं न वा यस्य सिद्धता कर्तव्या सम्यक्तया अवगम्य आगन्तव्यम् यदि शङ्का अस्ति चेत् प्रतिपादनीया तथा न किन्तु स्पष्टीकर्तव्यम् सः वदति यद्